सन्ति महामान्याः वरिष्ठाः शाब्दिकाः पीतपातञ्जलजलाः आचार्यः गोपोन्नमिश्रवर्याः अस्माकं सर्वेषां ज्येष्ठभ्रातरः आचार्याश्च सौभाग्यार्थे समागताः सन्ति। विषयोऽपि महान् वर्तते। प्राच्य पाश्चात्य व्याकरण परंपरा संक्षिप्त कालेन एव आचार्याणां मुखारविन्दात् वैश्वस्यामः। अद्य प्रारंभे आचार्य यथा वयं निर्दिष्टाः तथा सत्पथि महोदयानामपि निर्देशानुसारं सत्यव्रत शास्त्री महोदयानां दिवंगत कारणात् अत्र शोक प्रस्तावं समुपस्थाप्य आदौ एका सभा शोक सभा नहीं केवलमेव स्मरणमात्रं रात्रिजपपूर्वं तेषाम् आत्मनः शान्त्यर्थं वयं प्रार्थनां करिष्यामः। अस्माकं कदाचित् सौभाग्यं यत् व्यासश्री पक्षतः व्यासश्री विशिष्ट सम्मानं रूप्यपदकादिभिः सह अत्रैव वेदव्यासस्थले तेषां कृते अस्माभिः आयोजितमेव। अतः वयं सर्वे संतप्ताः दुःखिताः। अहं तु अनुरुन्धे आचार्य हरिकृष्ण सत्पथि महोदयाः शोकप्रस्तावम् उपस्थापयन्तु, तदनन्तरं कार्यक्रमं करिष्यामः। श्रोतः अतीव भवद्भ्यो विनिवेदयामि यत् अस्माकं सर्वेषां गुरवः पुरस्कार विजेतारः केंद्र साहित्य अकादमी प्रभृति बहु पुरस्कार विजेतारः सुप्रसिद्धाः संस्कृत विद्वांसः डॉक्टर सत्यव्रत शास्त्रिणः अस्माकं सविधे न विद्यन्ते। अद्य 11:15 देहल्यां संजाताः आजीवन साधकाः तपस्विनः मनस्विनः सत्यव्रत शास्त्रिणः अप्रतिद्वन्द्विनः विद्वांसः सर्वदा तत्र 10 दिनेभ्यः प्रागपि मया सार्धं तेषां वार्तालापः सञ्जातः। चञ्चलाः सम्प्रति तेषां वयक्रमः प्रायशः 93-94 भविष्यति, तथापि तस्मिन्नपि वयसि ते तत्पराः आसन्। बहूनां ग्रन्थानां प्रणेतारः मानानां ते अधिकारिणः राष्ट्रपति पुरस्कार प्रभृतयः पुरस्काराः तेषाम् अहमहमिकया करगताः आसन्। उत्कलप्रदेशेन सार्धं तेषां सम्पर्कः अविस्मरणीयः। श्रीजगन्नाथ संस्कृत विश्वविद्यालयस्य यद्यपि प्रह्लाद प्रधान महोदयाः आसन्, तथापि तत्र सर्वप्रथम कुलपतयः भवन्ति प्रोफेसर डॉक्टर सत्यव्रत शास्त्री महोदयाः। ते पद्मविभूषण उपाधिधारिणः। प्रह्लाद प्रधान महोदयानां तत्र सर्वप्रथमं न तो कमिटी द्वारा चयनं जातम्, अपितु एकः स्वतंत्र नियमः एक्ट मध्ये कृतः आसीत्, यत् प्रथम कुलपति रूपेण कियत्कालं यावत् यदि कश्चन प्रसिद्धः विद्वान् उपलभ्यते तर्हि तस्य नियुक्तिः भविष्यति। अधिकृत्य अस्माकं प्रोफेसर प्रह्लाद महोदयानां प्रधान महोदयानां प्रायशः 6 मासान् यावदेव नियुक्तिः आसीत्। ततः परं श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य सर्वांगीण प्रगतये ये कुलपति रूपेण तत्र योगदानं कृतवन्तः ते भवन्ति प्रोफेसर शास्त्रिणः। ततः पूर्वं वा तस्मिन् समये तेव दिल्ली विश्वविद्यालयस्य प्रोफेसर हेड ऑफ द डिपार्टमेंट
मम प्न्यः ते सख्यातेव गुरवः भवन्ति। अस्माकम् अस्माकं सम्पर्कः ते अस्माकं गुरवः कल्पाः संस्कृतजगतः पितामह कल्पाः एव भवन्ति। तेषां वियोगः न केवलं भारतभूखण्डस्य कृते समग्र विश्वस्य संस्कृतवाङ्मयस्य कृते एकं महत् शून्यस्थानं तेषां वियोगेन सञ्जातम्। तस्य शून्यस्थानस्य परिपूरणार्थं भविष्यकाले एव अहम् अनुमिनोमि शून्यस्थानस्य परिपूर्तिः नैव सम्भविता। यद्यपि ते अद्य तेषां पाञ्चभौतिकं शरीरम् अस्माकं सविधे न विद्यते, तथापि ते अस्माकं कृते सर्वदा एव ते अमृतस्य पुत्राः भवन्ति। तेषां व्यक्तित्वम् अमरं, तेषां कृतित्वम् अमरं, तेषां व्यवहारः अमरः, तेषां वात्सल्यम् अमरं, तेषाम् आचरणम् अमरं, तेषाम् उच्चारणमपि अमरं। सर्वं यावत्कालपर्यन्तं संस्कृतभाषा सत्यानां नाम कदापि विस्मृतं न भविष्यति। ते कदापि तत्र मृताः भवितुं नैव समर्थाः। ते महान्तः विद्वांसः तिरुपति संस्कृत विश्वविद्यालय पक्षतः तेषां कृते अस्माभिः भवितुं तत्र प्रभवामि यत् बहु सम्माननम् अस्माभिः कृतं। तेषां यत् कृतित्वं व्यक्तित्वं तदनुसारं तेषां सम्माननं कर्तुं न को प्रभवति। योग्याः भवन्ति यथा पी.वी. काने महोदयाः तथैव सत्यव्रतशास्त्री महोदयाः। अस्माकं द्वितीय संस्कृत कमिशन् तस्य ते सभापतयः अध्यक्षाः आसन्। तैः बहु विस्तृतं विवरणं समग्र भारतवर्षे संस्कृतस्य विकासार्थं प्रदत्तम्। अस्माकं तत्र दीक्षान्तसमारोहे तेषां कृते महामहोपाध्याय उपाधिः प्रदत्ता। ते अस्माकं पितृतुल्याः पितामहतुल्याः आदर्शभूताः पुरुषाः तेषाम् अद्य यत् निधनं सञ्जातं तत् अस्माकं कृते परमं दुःखदायकं शोकपूर्णं भवति। अतः करणाः अस्माकं व्यासश्री परिवारस्य अयमेव संयोगः यत् यथा व्याकरण शृङ्खलायाः वा व्याकरण ज्ञान महायज्ञस्य परिपूर्तिः अद्य भवति, पूर्णाहुतिः भवति। पूर्णाहुति प्रदानार्थं ये अद्य समागताः ते महान्तः वैयाकरणाः वाराणसीतः आगताः। गुर्जर प्रदेशे सोमनाथ संस्कृत विश्वविद्यालये कुलपतयः आसन् प्रोफेसर गोपबन्धु मिश्र महोदयाः। सत्यव्रतशास्त्रिणां ते अतीव आदरणीयाः। कुतः? अतः प्रायशः अहं तेषां सर्वेषु संवत्सरेषु आमन्त्रणं कृतवान्। मम एकमेव उद्देश्यम् आसीत् यत् तेषां दर्शनं मम प्रतिभावन्तः छात्राः कुर्वन्तु। तेषां दर्शनेन प्रेरणा प्राप्यते, उत्साहः प्राप्यते, लभ्यते। कुतः? ते आदर्शभूताः, रोल् मॉडेल् भवतु। अद्य व्यासश्री परिवारस्य ये अद्य विद्वांसः उपस्थिताः सन्ति
ते सर्वे सत्यव्रत शास्त्रिणां प्रशंसकाः शिष्याः भक्ताः अतः आगच्छन्तु सर्वे उत्थाय निमेषद्वयं यावत् भगवतः सविधे प्रार्थनां करिष्यामः। जब तेषां पंचभौतिक शरीरस्य मुक्तिर्भवतु आत्मनः मुक्तिर्भवतु तेषाम् आशीर्वादः अस्माकं सर्वेषां भारतवर्षस्य संस्कृतविदुषाम् उपरि निरन्तरमेव पततु। तेन तैः यस्य युगस्य आरम्भः कृतः तेषां निधनेन तस्य युगस्य परिसमाप्तिर्जाता। एतत् सत्यम्। एकशताब्दीं यावत् 100 वर्षाणि यावत् एव तैः साधना कृता। तेषां पितरः चारुदेव शास्त्रिणः महान्तः विद्वांसः काव्यकाराः सत्यव्रतसेवो ते भवन्ति गुरवः विश्वगुरवः ते भवन्ति। न केवलम् अस्माकं भारतवर्षस्य विदुषां परमगुरवः गुरवः विश्वगुरवः ते भवन्ति। तेषाम् आशीराशिः सर्वेषाम् उपरि पततु। तेषां मार्गदर्शनम् अस्माकं सविधे तथैव भवतु। ते सूक्ष्मशरीरेण सार्धम् अस्माभिः सार्धं स्थित्वा अस्मान् प्रोत्साहयन्तु इति भगवतः सविधे आगच्छन्तु। सर्वे प्रार्थनां करिष्यामः। तेषाम् आत्मनः सद्गतिरेव भवतु इति उक्त्वा सर्वेषां पक्षतः अहं पुनरेकवारं तेषां परम पावन चरण नलिनयोः प्रणिपातं प्रणामाञ्जलिं श्रद्धेन सर्वेभ्यः तत्र भवद्भ्यो अनुरोधं करोमि। आगच्छन्तु निमेषद्वयं यावत् शान्ति प्रार्थनां करिष्यामः। अस्तु। हरिः ओम। प्रारंभिक ओम शांति शांति शांति। अस्तु। धन्यवादाः आचार्याः। हरे कृष्ण सरस्वती महोदयः। इदानीं इयं प्रथमा सभा समाप्ता। इदानीं तु ज्ञानयज्ञस्य प्रारम्भः भविष्यति। अद्य कार्यवशात् एव अस्माकं ये संयोजकाः प्रियव्रत मिश्र महोदयाः IGNC मध्ये कार्यरताः सन्ति। अतः कार्यक्रमम् एवं संयोजयिष्यन्ति आचार्यः प्रशांत कुमार महलावर्याः। अहम् अनुनन्दे प्रशांत कुमार महलावर्याः इदानीं कार्यक्रमं तु प्रारम्भयन्ति इति। आदौ दुर्गाशरणं। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजिते शतज्ञानदीप व्याख्यानमालायाः अद्य भवति 270तमं व्याख्यानं व्याकरण श्रृंखलायाः
द्वाविंशतितमं व्याख्यानम् अद्य प्रचलति। अत्र उपस्थिताः अस्य चर्चासत्रस्य सभापतयः आचार्याः हरिकृष्ण सत्पथि महोदयानां चरणकमलयोः प्रणतिततिं विनिवेद्य अहम् इदानीम् अनुरुन्धे तिरुपत्याः आचार्याः दुर्गाशरणरथ महोदयान् अनुरुन्धे वैदिकमन्त्रोच्चारणेन सह कार्यक्रमं प्रारम्भयन्तु इति। दुर्गाचरणरथ महोदय। श्रीगुरुभ्यो नमः। हरिः ओम्। उपतवाग्ने दिवे दिवे दोषावस्तरधिया वयम् नमो तमेमसि राजन्तमध्वराणां गोपामृतस्य दीर्घ वर्धमानग्रस्वेदमे सन्नाः पितेव सूनवे यनुभोवा सचस्वानस्वस्तये अग्ने तवन्नो अन्तम उत त्राता शिवो अवरूथ्याः वसुराग्निर्वसुश्रवा अच्छा नक्षत्रियमत्तयः तन्तिष्ठति नायो नूनमि तनो बोधिश्रुधि हवो मुरुष्याणो अघायतः सोमस्मात्। श्रीगुरुभ्यो नमः। हरिः ओम्। धन्यवादाः दुर्गाशरणरथ महोदयाः। अद्य चर्चासत्रस्य सभापतयः किस् विश्वविद्यालयस्य अपि च तिरुपतौ अवस्थितस्य राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिचराः, इदानीं भुवनेश्वरे अवस्थितस्य किट् विश्वविद्यालयस्य अध्यात्म धर्म विद्या अध्ययन केन्द्रस्य अध्यक्षरूपेण विराजन्ते अस्माकं समेषां गुरवः भारतायनं प्रभृतीनां महाकाव्यानां रचयितारः आचार्याः हरिकृष्ण सत्पथि महोदयाः। एते भारतमातुः वरपुत्रेषु अन्यतमः सन्ति। एतेषां मार्गनिर्देशेन अयं कार्यक्रमः प्रचलति इति हेतोः तेषां गुरुवर्याणां चरणकमलयोः प्रणमाञ्जलिं व्याहरामि। अद्य सभायाः ये भवन्ति आधारपुरुषाः ते अस्माकं समेषां परिचिताः उत्कलमातुः वरपुत्रेषु अन्यतमाः। न केवलं भारतवर्षे भारताद् बहिः येषां निर्मलं यशः विचरितम् अस्ति ते भवन्ति गुर्जरप्रदेशे वेरावल इति स्थाने अवस्थितस्य श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः, इदानीं काशी हिंदू विश्वविद्यालयस्य संस्कृत विभागस्य वरिष्ठाः आचार्याः गोपबन्धु मिश्र महोदयाः। एतेषां विषये किं वा अहं वच्मि। एते महोदयाः फ्रांस देशे अवस्थितस्य सर्बन् नोबेल विश्वविद्यालयस्य विजिटिंग प्रोफेसर रूपेण 6 अक्टोबर 2010 तः 13 जुलाई 2012 पर्यन्तं कार्यं कृतवन्तः। वस्तुतः एते उत्कलीयाः। उत्कल प्रदेशस्य नयागढ़ मंडले बिरुड इति स्थाने एतेषां जन्म। राष्ट्रीय संस्कृत संस्थानतः शास्त्री उपाधिं, विश्वभारती शान्तिनिकेतनतः एमए इति उपाधिं लब्धवन्त इमे। जर्मन भाषायामपि एतेषां महती दक्षता वर्तते। पटना विश्वविद्यालयतः विद्यावारिधि PhD इति उपाधिं प्राप्तवन्तः। BKS यूनिवर्सिटी आरा इत्यतः D.Litt उपाधिम् अपि इमे प्राप्तवन्तः। आरा इति स्थाने अवस्थितस्य महाराज महाविद्यालये एतेषाम् अध्यापनकार्यस्य प्रारम्भो अभवत्। अनन्तरम् इमे 2004 तमे वर्षे काशी हिंदू विश्वविद्यालये रीडर रूपेण, पुनः 2005 तमे
2005 इति वर्षतः इदानीं यावत् आचार्यपदवीं तत्र एव अलङ्कुर्वन्ति। श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिरूपेण 24 सेप्टेम्बर् 2018 तः कार्यं सम्पाद्य पुनः इदानीं काशी हिंदू विश्वविद्यालयस्य आचार्यपदवीम् अलङ्कुर्वन्ति। आचार्यकक्षायां 22 वर्षाणि अध्यापनानुभवः एतेषां सन्ति। एतेषां तत्त्वावधानेन 27 छात्राः विद्यावारिधि PhD इति उपाधिं प्राप्तवन्तः। 7 पुस्तकानि प्रकाशितानि सन्ति एतेषां। JRF नेट इति परीक्षाोपयोगी पुस्तकमपि एतेषाम् अस्ति। बहूनि पुस्तकानि सम्पादितानि आचार्यैः। आचार्याणां बहवः प्रबन्धाः प्रकाशिताः सन्ति। अतः महदिदं सौभाग्यम् एतादृशाः विद्वांसः अस्माभिः सह संयुक्ताः सन्ति। तान् महोदयान् व्यासश्री परिवारपक्षतः स्वागतं करोमि। अद्य एतेषाम् आलोच्य विषय वर्तते व्याकरणशास्त्रस्य प्राचीन अर्वाचीन परम्परा। वयम् अद्य शृणुमः व्याकरणशास्त्रस्य प्राचीन अर्वाचीन परम्परा विषये। अद्य चर्चासत्रे समीक्षकरूपेण ये अत्र उपस्थिताः भवन्ति ते भवन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः। न केवलं भारतवर्षे अपितु भारतात् बहिः अपि लब्ध प्रतिष्ठातरः वैयाकरणाः, अप्रतिम वैयाकरणाः आचार्याः किशोरचन्द्र पाढी महोदयाः। ते अद्य प्रारम्भतः शेषपर्यन्तम् अत्र यानि व्याख्यानानि सञ्जातानि तस्मिन् विषये समीक्षां करिष्यन्ति। इति हेतोः तान् महोदयान् अत्र अहं व्यासश्री परिवारपक्षतः स्वागतं करोमि। अत्र अस्माकम् आयोजकाः अलङ्कारिकाः तत्र आशु कवयः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः उपस्थिताः सन्ति। तान् महोदयान् व्यासश्री परिवारपक्षतः अहं स्वागतं व्याहरामि। अत्र बहवः विद्वांसः अस्माभिः सह संयोजिताः सन्ति। अत्र डॉक्टर सुनेली देई महोदयाः अस्माभिः सह संयोजिताः सन्ति। हरेकृष्ण पट्टजोशी महोदयाः अपि अस्माभिः सह सन्ति। अत्र अस्माकं श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः राधामाधव दास महोदयाः यद्यपि अद्य न सन्ति ते अत्र आगत्य अस्मान् उत्साहितवन्तः। इति हेतोः व्यासश्री परिवारपक्षतः तेषां महोदयानां स्वागतं करोमि। अत्र ये सर्वे शोधछात्राः गवेषकाः ये तावत् सर्वे श्रोतारः अध्यापकाः अध्यापिकाः अत्र संयोजिताः सन्ति। सर्वेभ्यः अहम् अत्र व्यासश्री परिवारपक्षतः साधुवादं व्याहृत्य इदानीम् अस्य चर्चासत्रस्य ये भवन्ति सभापतयः अस्याः सभायाः किम् उद्देश्यं व्याकरणशृङ्खलायाः यत् उद्देश्यम् आसीत् तस्मिन् विषये ते इदानीं उपस्थापयिष्यन्ति। इति हेतोः आचार्याः हरेकृष्ण सत्पथी महोदयः अनुरुध्यन्ते अस्याः सभायाः उद्देश्यम् अस्माकं समीपे उपस्थापयन्तु इति। आचार्याः हरेकृष्ण सत्पथी महोदयः। धन्यवादाः प्रशांत कुमार महला महोदयाः। भवन्तः महान्तः वैयाकरणाः। वयं सर्वे भवतां सविधे साधुवादं समर्पयामः। व्याकरण शृंखलायां 20 भाषणानि अत्र सम्पादितानि। तेषां सर्वेषां भाषणानां भवन्तः एव मुख्य संयोजकाः। अतः भवन्तः अस्माकम् अतीव सहृदयाः विद्वांसः संयोजकाः बुद्धेश्वर षडङ्गी महोदयाः सन्ति। प्रियव्रतः अद्य न विद्यते परन्तु सः अस्माभिः सार्धं सर्वदा एव संयुक्तः अस्माकं सविधे विद्यन्ते।
कुलपतिचराः जगन्नाथ संस्कृत विश्वविद्यालयस्य प्रोफेसर किशोर चंद्र पाढ़ी महोदयाः तेषां कृते अहं स्वागतं विनिवेदयामि। अद्य अस्माकं ये मुख्य आधारपुरुषाः भवन्ति ते अप्रतिद्वन्द्विनः वैयाकरणाः पाणिनि व्याकरणवांशः प्रोफेसर गोपबन्धु महोदयेन सूचना प्रदत्ता ते अस्माकं सर्वेषां गौरवभूताः उत्कलमातुः योग्यतमाः पुत्राः उत्कलप्रदेशस्य अपि गौरवभूताः भवन्ति। सोमनाथ संस्कृत विश्वविद्यालये यदा ते कुलपतयः आसन् तेषां कार्यकालसमये बहु उन्नतिमूलकं कार्यं तत्र सम्पादितं, येन तेषां तत्र कार्यकाल सम्पूर्ति समये नागपक्षतः यत् मूल्यायनं सञ्जातं तस्मिन् मूल्यायने ते A+ ग्रेड प्राप्तवन्तः। यत् A+ ग्रेड भवति समग्र गुर्जर प्रदेशस्य कृते अपि दुर्लभम् आसीत्। अतः अहं चिन्तयामि सः एकः एव कुलपतिः समग्र भारतवर्षे यः गुर्जर प्रदेशस्य मुख्यमन्त्रिणा एकस्य राष्ट्रस्य राज्यस्य मुख्यमन्त्रिणा साक्षात् एव अभिनन्दितः। अतः कदाचित् अपि मया न दृष्टं मन्त्रिणः कुलपतीनां कृते अभिनन्दनं विनिवेदयन्ति, किन्तु अत्र गुर्जर प्रदेशे ते मुख्यमन्त्रिणः गुर्जर सर्वकाराः एवं सन्तुष्टाः सञ्जाताः ते सानन्दं सादरं सश्रद्धं गोपबन्धु मिश्र महोदयेभ्यः पटेल महोदयाः अभिनन्दनं विनिवेदितवन्तः। तैः एतत् प्रशंसनीयं कार्यं कृतं किमर्थं? तेषां प्रज्ञा विद्यते, प्रतिभा विद्यते, प्रशासनकौशलं विद्यते। प्रशासनकौशलं भूमिः क्या एव ते महान्तः वैयाकरणाः। मया दृष्टं न केवलं गुर्जर प्रदेशे समग्र विश्वे तेषां कृते विदुषाम् आदरः भवति, यतः ते पारम्परिकरीत्या व्याकरणस्य अध्ययनं कृतवन्तः, प्राच्यरीत्या पाश्चात्यरीत्या अपि ते व्याकरणस्य अनुशीलनं कृतवन्तः, अनुसन्धानं कृतवन्तः। ते एमे कक्षायां व्याकरणं पठितवन्तः, अतः शास्त्रीकक्षायां व्याकरणं पठितवन्तः पारम्परिकरीत्या, एमे कक्षायां पाश्चात्यदृष्ट्या, पुनः आचार्यकक्षायां पारम्परिकदृष्ट्या, तदनन्तरं PhD D.Litt मध्ये अपि उभयदृष्ट्या एव तैः शोधप्रबन्धः प्रस्तुतः। अतः तेषामपि गुरवः विश्वविदिताः विश्ववन्दिताः गुरवः भवन्ति। अद्य अस्माकं परमं सौभाग्यं यत् पूर्णाहुति प्रदानार्थं होतृरूपेण अद्य समुपस्थिताः। गानयज्ञस्य व्याकरण गानयज्ञस्य यः शुभसङ्कल्पः शुभारम्भः सञ्जातः 25 व्याख्यानेभ्यः प्राक् तेषां 25 व्याख्यानानाम् अद्य परिसमाप्तिर्भवति। पूर्णतां जाति एव। अतः पूर्णतावसरे ते आगच्छन्ति। अद्य पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णमादाय पूर्णमेवावशिष्यते। गोपबन्धु मिश्र महोदयाः पूर्णतायाः प्रति ते पूर्णाहुति प्रदानार्थमेव अस्माभिः आमन्त्रिताः। तेभ्यः महोदयेभ्यः परिवारपक्षतः सर्वेषां पक्षतः पुनरेकवारम् अभिनन्दनम् अभिवादनं विनिवेदयामि। बहुपाश्चात्य देशेषु तेषां भ्रमणं जातं। पुरस्तात् प्यारिस् इति यदा ते प्यारिस् नगरे आसन् तैः एकः भ्रमणवृत्तान्तः लिखितः, यः अतीव शोभनीयः ग्रन्थः, यस्य ग्रन्थस्य हिन्दीभाषायाम् अनुवादः सञ्जातः।
भाषान्तरेषु अपि अनुवादः प्रचलति। तेनैव प्रकारेण व्याकरणम् आधारीकृत्य प्राचीन व्याकरणम् आधारीकृत्य काशी परंपरानुसारेण तेषां महती दक्षता, महती निपुणता, महती गतिः विद्यते। अतः तेव यथार्थ पुरुषाः भवन्ति, जे प्राच्य परंपरामाधारीकृत्य, पाश्चात्य परंपरामाधारीकृत्य, प्राचीन परंपरामाधारीकृत्य, नवीन परंपरामाधारीकृत्य व्याकरणस्य अध्ययनम्, अध्यापनम्, अनुशीलनम्, अनुसन्धानं वा कथं कुर्यात्, कथं भवति, कथं च कर्तव्यम् एतस्मिन् विषये ते स्वकीयम् अभिमतम् अद्य प्रदास्यन्ति। तेषाम् अभिमतं सर्वेषाम् उपादेयं लाभदायकं भविष्यति। तत्र अस्माकम् उद्देश्यं भवति, आभिमुख्यं भवति यत् अतीव सरलेन उपायेन शास्त्राणां, व्याकरण प्रभृतीनां शास्त्राणां, वेदादीनां शास्त्राणां यत् तत्त्वं, यत् तथ्यमस्ति तस्य तेषां सर्वेषां तत्त्वानां, तथ्यानाम् अनुसन्धातॄणां समक्षं, पाठकानां समक्षं, श्रोतॄणां समक्षं परिवेषणम्। एतेन विशेषतः विद्यार्थिनः, गवेषकाः, छात्राः, अध्यापकाः उपकृताः भवन्ति। अस्माकं तदेव लक्ष्यं। काव्यशास्त्र विनोदेन कालो गच्छति धीवताम्। अतः अहं चिन्तयामि अस्माकं परिवारः व्यासश्री अनुष्ठानं, महर्षि वेद व्यास गवेषणा प्रतिष्ठानम् एकमेव अनुष्ठानं, न केवलं भारत भूखण्डे अपितु समग्र विश्वे अनन्यसाधारणम् अनुष्ठानं। यदनुष्ठानं पठ्यतः द्वयात् प्राक् प्रतिरविवासरम् एतादृशः शास्त्र संवर्धन कार्यक्रमः प्रचलति। नान्येन केनचित् अनुष्ठानेन एवं भूतः कार्यक्रमः कृतः एतावता कालेन। अहं तु चिन्तयामि यदा 100 व्याख्यानानां परिसमाप्तिर्भविष्यति तदा अस्माकम् अनुष्ठानस्य, गवेषणा प्रतिष्ठानस्य नाम अवश्यं गिनीस् बुक ऑफ रेकॉर्ड इत्यत्र प्रयास्यति। यतः संस्कृत भाषायां, संस्कृत शास्त्राणां परिवर्धनार्थं, संवर्धनार्थं एकेन एव अनुष्ठानेन निरवच्छिन्नतया प्रयासः कृतः वर्षत्रयं यावत्, वर्षचतुष्टयं यावत्। पुनः अस्माकं प्रचलिष्यति। एतेषां सर्वेषां व्याख्यानानां क्रमशः परिप्रकाशनं भविष्यति। यावत् कालपर्यन्तं समग्र ज्ञान गंगा द्वारा समग्र वसुंधरा पवित्रिता न स्यात् तावत् पर्यन्तम् इयं धारा प्रचलिष्यति। इयम् एका गंगायाः धारा भवति। गंगायाः धारा यथा भारत भूखण्डं पवित्रयति तदा अस्माकं ज्ञानयज्ञस्य इयं धारा एव समग्रं वसुंधरामेव पवित्रयति। भवतु अद्य गोपबन्धु मिश्र महोदयानां भाषणं वयं सर्वे शृणुमः। पाणिनीय व्याकरणस्य व्याख्यानं, तस्य अनुसन्धानं, तस्य अनुशीलनं विभिन्न दृष्ट्या सम्प्रति भवति। पारंपरिकरीत्या यदा व्याकरणस्य अध्यापनम्, अध्ययनं क्रियते, आधुनिकदृष्ट्या अपि व्याकरणस्य महत्त्वपूर्णम् अनुसन्धानं क्रियते, महत्त्वपूर्णम् अध्ययनं क्रियते। इतः पूर्वं कंप्यूटर वा संगणक यन्त्रे व्याकरणस्य का आवश्यकता? भाषा विज्ञानात् अध्यापन, शब्द निर्माण प्रसंगे पाणिनीय व्याकरणस्य का प्रासंगिकता? एतेषु विषयेषु किंचित किंचित आलोचनं कृतम्। कथनस्य अयमेव अभिप्रायः, व्याकरणं सर्वदा एव प्रासंगिकम्। वैज्ञानिक विज्ञान युगे प्रासंगिकम्, पारंपरिक युगे एव प्रासंगिकम्। अतः साधुगतं कानादं पाणिनीयं च सर्वशास्त्रोपकारकम्। साहित्य शास्त्रस्य स्थितिर्नास्ति न विद्यते, दर्शन शास्त्राणां स्थितिर्नास्ति यदि व्याकरणं नास्ति। एतदर्थं व्यासश्री परिवारस्य स्थितिर्नास्ति यदि वैयाकरण महत्व महान्तः वैयाकरणाः
पाढ़ी प्रमुखाः राधा माधव दास प्रमुखाः गोपबंधु मिश्र प्रमुखाः यदि तेषाम् आशीर्वादः न स्यात्। अतः वयं धन्याः, अस्माकम् अनुष्ठानं धन्यं तेषां सान्निध्येन। अलेक्चन्द्र षडङ्गी महोदयाः तेपि मध्ये मध्ये आगच्छन्ति, तेषामपि आशीर्वादः विद्यते। अतः सफलरूपेण साफल्येन एव 25 व्याख्यानानां परिसमाप्तिः जाता इति महान् आनन्दस्य विषयः। यम् एका अभूतपूर्वा सफलता भवति। 25 व्याख्यानेषु व्याकरणशास्त्रस्य अहं चिन्तयामि 25 मुख्यतत्त्वानाम् आलोचनमत्र सञ्जातम्। अतः उक्तं ये 25 तत्त्वज्ञाः 25 तत्त्वज्ञाः जत्र कुत्र आश्रमे वसन् जटे गुण्डशिखे वापि मुच्यते नात्र संशयः। जैः 25 व्याख्यानानां श्रवणं कृतं ते धन्याः, ते भाग्यवन्तः, ते सौभाग्यवन्तः। अब तेषां ज्ञानराज्ये अबाध प्रवेशः एव भविष्यति, निर्बाध विचरणम् एव भविष्यति। अलंकार शास्त्र प्रसंगे जत्तु सर्वेषां शास्त्राणाम् एव तत्र सारभूतं शास्त्रं भवति, आनन्ददायकं शास्त्रं भवति, रसप्रदायकं शास्त्रं भवति। अलंकार शास्त्र काव्यतत्त्वं जत्र शास्त्रे सर्वेषां शास्त्राणां समन्वयः भवति। सागर सदृशं जत् शास्त्र सर्वासां नदीनां जत्र समन्वयः तादृशस्य शास्त्रस्य इतः परं तादृशस्य यज्ञस्य प्रारम्भः भविष्यति। अतः अद्य गोपबन्धु मिश्र महोदयाः एकस्य यज्ञस्य समापनं करिष्यन्ति, पुनः अपरस्य यज्ञस्य अपि शुभसङ्कल्पम् अपि विधास्यन्ति। ततः जतः ते साहित्यिकाः आलङ्कारिकाः तेपि वैयाकरणाः, तेपि भाषाविज्ञानविदः, तेपि काव्यकाराः कवयः भवन्ति। ते यदा आरामध्ये आसन् सम्प्रत्यपि तेषाम् एका पत्रिका प्रकाशिता आसीत्, यस्यां पत्रिकायां तेषां सुन्दरश्लोकाः सर्वदा प्रकाशिताः आसन्। ते संस्कृतस्य कृते समर्पितप्राणाः भवन्ति, ते तपस्विनः महस्विनः भवन्ति, आजीवनसाधकाः भवन्ति। भवतु पुनरेकवारं तेभ्यः अहं कृतज्ञतां विनिवेदयामि। अद्य ये उपस्थिताः सन्ति तेभ्यः मम शुभाकाङ्क्षाः, विशेषतः ये कनिष्ठाः विद्यार्थिनः, अनुसन्धातारः तथा अस्माकं गवेषकाः विद्यन्ते, तेभ्यः मम शुभाशीर्वादः। ते व्यासश्री परिवारेण सार्धं सर्वदा संयुक्ताः भवन्तु। अहं भवतां कृते आदेशं न ददामि। अयमेव मम विनम्रः अनुरोधः। भवतां कल्याणं भविष्यति, अस्माकं कल्याणस्य आवश्यकता नास्ति। वयं तु अस्माकं आयुषा भवतः सर्वान् आयुष्मतः कर्तुं, अतः भवन्तः सर्वे संयुक्ताः भवन्तु। भवतां कल्याणं भविष्यति, उपकारः भविष्यति। येषां नेट् न जातं तेषां नेट् भविष्यति। तेषाम् अध्यापना विषये सम्प्रति वृत्तिर्न प्राप्ता ते अचिरेण एव वृत्तिं प्राप्स्यन्ति। जतः सम्प्रति कम्पिटेटिव् एज् भवति, येषां प्रदर्शनम् उत्तमं भवति ते अवश्यं वृत्तिं प्राप्नुवन्ति। अद्य तत्तत् तेनः दिवसाः गताः, दिवसेषु नेपोटिजिम् फेवरेटिजिम् एव कार्यम् आसीत्। सम्प्रति तु तादृशी स्थितिः नास्त्यति, तेषां चयनं भवति, नो चेत् समाजः तत्र विद्रोहं करोति। अतः भवन्तः सर्वे धैर्यम् अवलम्ब्य व्यासश्री परिवारेण सार्धं संयुक्ताः भवन्तु। अवश्यं भगवान् भवतां वृत्तिं विधास्यति, भवतां मङ्गलं विधास्यति इति उक्त्वा पुनरेकवारं सर्वेभ्यः अभिवादनं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। भवताम् आशीर्वादेन वयं कृतकृत्याः।
अतः भवतां चरणकमलयोः प्रणतिततिं व्याहरामि। अयं स अवसरः समागतः येषां मुखारविन्दात् सुधामयी वाणीः श्रोतुं वयं सर्वे अत्र उपस्थिताः भवामः। भवन्तः जानन्ति ते भवन्ति काशी हिंदू विश्वविद्यालयस्य संस्कृतविभागस्य वरिष्ठाः आचार्याः गोपबन्धुमिश्र महोदयाः। अतः इदानीं तान् महोदयान् अनुरुन्धे तेषां वैदुष्यपूर्णं व्याख्यानम् उपस्थापयन्तु इति। महोदयाः। गङ्गातरङ्गरमणीयजटाकलापम् गौरी निरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणसीपुरपतिं भज विश्वनाथम्। नीलाचलनिवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्याम् जगन्नाथाय ते नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। व्यासश्री व्याख्यानमालायां व्याकरणम् आश्रित्य समाहितेषु व्याख्यानेषु अद्य अस्मिन् सम्पूर्तिसत्रे सभापत्यं निर्वहन्तः अस्माकं सर्वेषामपि परमश्रद्धेयाः परमपूज्याः मार्गदर्शकाः, विशेषतः मम विषये वर्षाणि न जाने कति वर्षाणि यावत् आदितः इदानीं यावत् निरन्तरम् अनुग्रहं वर्षयन्तः ये सन्ति, कृपावारी द्वारा माम् आप्लावयन्तः सन्ति, प्रत्यक्षं परोक्षं सर्वथा अपि ते अस्माकं भवन्ति पूज्याः आचार्य हरे कृष्ण सत्यवती महोदयाः। तेषां कृते सर्वादौ प्रणति ततिं निवेदयामि। अत्र विद्यमानाः श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः परम विद्वांसः वैयाकरणः लब्धप्रतिष्ठाः प्रोफेसर किशोरचंद्र पाढ़ी महोदयाः, संचालक महोदयाः प्रोफेसर प्रकाश कुमार महाल महोदयाः, प्रशांत कुमार महाल महोदयाः, मान्याः बुद्धेश्वर षडंगी महोदयाः, मम इदानीं यत्र नाम दृश्यते मान्याः सावित्री महोदयाः, अन्ये च सर्वे विद्वांसः विदुष्यश्च भ्रातरः भगिन्यश्च। परमम् इदं सौभाग्यं मम यत् व्यासर्षि व्याख्यानमालायां दूरस्थितोऽपि एषः भवद्भिः स्मृतः आहूतः अस्मिन् अवसरे किञ्चित् भवतां पुरतः वक्तुम् अवसरः कल्पितः। एतदर्थं सर्वादौ मान्य सभापति महोदयेभ्यः, संचालक महोदयेभ्यः, संयोजक महोदयेभ्यः एतावत् विशिष्टं कार्यं साधयन्तः सर्वेपि साधकाः भवन्तः वर्षद्वयं यावत् इदानीं निरन्तरम् एतादृशम् अभूतपूर्वं कार्यं संशोधन विषयकं चिन्तनं साधयन्तः सन्ति परमसाधकाः भवन्तः सर्वेपि मम कृते पूज्याः। सर्वेषां चरणकमलेषु प्रणतिं विनिवेदयामि। एक
अद्य बालदिवसः अस्ति इति वयं जानीमः। 14 नवेम्बर् दिवसः बालदिवसः। अहं मम बालत्वं स्मरामि। अनधीतशास्त्रः बालः इति कथ्यते शास्त्रकारैः। अतः अयं बालः एतस्मिन् विषये महति शास्त्रसमुद्रे केवलं तटे कदाचित् उपविश्य बालुकाकणान् आदाय क्रीडन् कश्चित् बालः भवद्भिः स्मृतः। अतः बालदिवसे अस्मिन् एषः बालः सर्वेभ्यः भवद्भ्यः वृद्धेभ्यः, ज्ञानवृद्धेभ्यः, पुनः निष्ठावृद्धेभ्यः, श्रद्धावृद्धेभ्यः वारं वारं प्रणतिं विनिवेदयति। बालदिवसस्य पूर्तिं काङ्क्षते अपि। अर्थात् सर्वेषां यत् मनसि अन्तःकरणे शास्त्रविषयक बालत्वम् अस्ति तद् वृद्धिम् आप्नुयात्। एषः प्रयत्नः भवद्भिः क्रियमाणः अस्ति। एषः साफल्यं व्रजेत्। अद्य पूज्यश्लोकानाम् आचार्य सत्यव्रतशास्त्री महोदयानाम् अपि मरशरीरत्यागः यद्यपि सर्वेषां कृते षोडभ्यः नास्ति, अषोढः अयं प्रसङ्गः, तथापि एतत् शरीरं तु गच्छति, किन्तु ते यथा अस्माकं सभापति महोदयैः अन्यैः शतपथिवर्यैः उक्तं ते सुतराम् अमराः एव सन्ति। अस्माकं हृदयेषु वसन्तः न केवलम् अस्माकं सर्वेषामपि, तथा तेषां व्यवहारः, आचारः, शास्त्रज्ञानं बहु किमपि। अतः तेषां स्मृतौ अपि पुनः एकवारं मम पक्षतः श्रद्धाञ्जलिं विनिवेदयामि। मम उपरि तेषां महान् अनुग्रहः, महान् स्नेहः आसीत्, तथा सर्वेषाम् उपरि अपि आसीत्। इदानीं प्राच्य अर्वाचीन व्याकरण विषये, प्राचीन अर्वाचीन इति वयं वदामः। अतः प्राचीन व्याकरण, नव्य व्याकरण। यद्यपि अस्माकम् आरम्भः गुरुन् स्मरामः, आचार्य वनमाली मिश्र महोदयाः, आचार्य दिवाकरदास महोदयाः, आचार्य पूर्णचन्द्र त्रिपाठी महोदयाः, आचार्य चन्द्रशेखर दास महोदयाः, तेषां गुरवः आचार्य चिन्तामणि मिश्र महोदयाः। एते काशीतः या प्रेरणा प्राप्ता, एतैः नव्य व्याकरण शैली प्रारब्धा। नव्य व्याकरण विषये नव्यत्वं नाम नव्यं वा प्राचीनं वा एतत्तु सापेक्ष संज्ञा भवति, सापेक्षिकम् एव। प्राचीनत्वं नाम किञ्चित् नवीनत्वम् आदाय प्राचीनत्वं विचार्यते। तथा च नव्यत्वं नाम कुत्रचित् प्राचीनत्वम् अस्ति, अतः नव्यत्वम्। इतरेषु शास्त्रेषु तथा नव्य न्याय भी प्रवर्तते। नव्य न्याय शैली काचित् विशिष्टा शैली प्रारब्धा, अतः सा नव्य न्याय शैली इति कथिता। अतः प्राचीनत्वं नाम एतस्य अपेक्षया प्राचीनत्वं। स्वयं आचार्यः पाणिनिः अपि 10 आचार्यान् स्मरति। अतः तस्मिन् समये अपि सोऽपि अर्वाचीनः एव आसीत् इति तस्य कथनम्, अर्थात अभिमतं महत्या श्रद्धया आचार्य पाणिनिः तान् स्मरति, उल्लेखपूर्वकं नामोल्लेखपूर्वकं तेषां मतानि संगृह्य एव चलति। अर्थात वैशद्यं प्राप्नोति। त्यागः न, नवीनता नाम प्राचीनताम् आदाय, तान् सर्वान् आदाय शैल्यां नावीन्यम्, उपस्थापने नावीन्यं, बोधे नावीन्यम् इति तादृश दृष्टिरेव अस्मिन् शास्त्रे प्रवर्तते। अतः एव स्वसमये एषः तन्त्रः, अर्थात् पाणिनीयं तन्त्रम्, एषः प्रसङ्गः तथाविधां प्रसिद्धिम् अवाप। यादृशीं प्रसिद्धिं प्राप्तुम् इतराणि शास्त्राणि, किञ्च व्याकरणे अपि इतराणि व्याकरणानि यानि प्रवर्तितानि उत्तरकाले, चान्द्रादि व्याकरणानि प्रवर्तितानि,
तानि तथा प्रसिद्धिं प्राप्तुं समर्थानि न जातानि। किमर्थं नाम महर्षि पाणिनेः एषः प्रसंगः अर्थात एषा व्यवस्था यस्यां व्यवस्थायां प्रथमम् अस्ति स्वीकृतिः एक्सेप्टेबिलिटी। प्रथमः प्रसंगः आदौ स्वीकारः। अतएव समकालम् आचार्येण उणादिपाठः अपि कृतः। अर्थात यद्यपि सः साक्षात् अर्थवत् अधातुर अप्रत्ययः प्रातिपदिकम् इति सूत्रम् उद्दिश्य लिखित्वा येन केन प्रकारेण यस्मात् कस्मात् अपि स्थानात् अभुत्पन्न प्रातिपदिकम् अपि स्वीकृतवान्। अर्थात सर्वथा सर्वाणि नामानि आख्यातजानि इति एकः नयुक्त समयः प्रचलितः आसीत्, किन्तु स्वयं आचार्यः पाणिनिः तथा न स्वीकरोति। सर्वाणि नामानि आख्यातजानि भवन्ति इति भविष्यन्ति तथा न। एकः प्रसंगः एकम् अभिमतं प्रचलति स्म, इदानीमपि चलति। सर्वेषां नाममात्र स्मरणेन तस्य व्युत्पत्ति अनुसन्धानं प्रचलति। सर्वेषां संस्कृत विदुषां प्रायः एषा प्रवृत्तिः भवति एव। सर्वत्र कोऽपि शब्दः भवतु नाम एवम् अपि मिया इति शब्दे मा धातोः डिया प्रत्ययम् इति विचित्य तेषामपि व्युत्पत्तिं कर्तुं प्रभवन्ति ते पंडिताः विद्वांसः। अर्थात सर्वेषां नाम्नां धातुजत्वं विवेचयितुम् एका प्रवृत्तिरासीत्, किन्तु महर्षि पाणिनिः अव्युत्पन्नानि अपि स्वीकरोति। तेन कारणेन उणादिपाठमपि स्वीकरोति। यत् उणादयो बाहुल्यं स्वीकरोति। बाहुल्यं मनुते। बाहुल्यं नाम किं? फ्लेक्सिबिलिटी, स्वीकृतिः। क्वचित् अप्रवृत्ति नियमानां सर्वत्र प्रवृत्ति भविष्यति तथा न। दन्तानां राजा दन्तराजः इत्यस्य स्थाने राजदन्तः स्यात् इति पाणिनिः दन्तराजः स्यात् इति न नियमयति, अपि तु राजदन्तः इति अस्ति, अतः निपातनद्वारा तस्य सिद्धिं दर्शयति। अर्थात न केवलं नियमनं करोति, उत्सर्ग अपवाद रीत्या सूत्राणि प्रणयति, अपि तु निपातनद्वारा, गणसूत्रद्वारा, गणपाठद्वारा, आकृति गण स्वीकृति द्वारा, पुनः उणादिपाठद्वारा सर्वेषामपि इतरेषामपि स्वीकृतिं आदधाति। एषा प्रथमः कल्पः एतस्मिन् तन्त्रे। अतः एव पाणिनीय तन्त्रस्य एतद् वैशिष्ट्यम् इतरेषु तन्त्रेषु नास्ति। सर्वथा एकरूपता अर्थात् एकनियमेन नियमान् आदाय एव प्रचलनीयम् इति भवति चेत् तर्हि तत्र तादृशी ओपेन्नेस्, मुक्तता, स्वीकृतिः नास्ति इति अयं भेदः दृश्यमानः अस्ति। अतः एव व्याकरणं यद्यपि वेदाङ्गं वेदस्य अंग मात्रमस्ति, तथापि स्वतन्त्रतया एकः भागः वेदाङ्गरूपः स्वतन्त्रतया शास्त्ररूपेण प्रतिष्ठितः। सहस्रेषु वर्षेषु अपि इदानीमपि अखिल विश्वस्मिन् व्याकरणं स्वतन्त्र शास्त्ररूपेण यत् प्रतिष्ठां प्राप्तवत् तदर्थं पाणिनीयतन्त्रमेव कारणम्। यद्यपि इतराणि व्याकरणानि आसन्, इदानीमपि सन्ति मुग्धबोधादि व्याकरणानि, किन्तु पाणिनीय व्याकरण कारणेन, तंत्र कारणेन एव एतस्य प्रसिद्धि तथा जाता। स्वतंत्र शास्त्र रूपेण प्रतिष्ठा प्राप्तये पाणिनीय तंत्रस्य वैशिष्ट्यम्। तत्र तत् प्राचीनत्वम् अस्माभिः कल्प्यते, कथ्यते, विचार्यते, विमृश्यते। प्राचीनत्वं नाम एका शैली, एका प्रक्रिया, एका रीतिः, यस्यां रीतौ सहस्राणि वर्षाणि गतानि। अर्थात तां रीतिम् आश्रित्य शास्त्राणि अध्येतव्यानि। महर्षेः पाणिनेः अष्टाध्याय्यां तेषाम् आचार्यत्वं साक्षात् वयं वदामः, ते केवलं पाणिनिः महर्षिः केवलं न, महर्षि पाणिनिः आचार्यः। सर्वपवित्र प्राणिः शुचौ उदेश अवकाशि स्थित्वा प्राङ्मुखः
आचार्यः नाम शिष्यान् यः पाठयति स्म, पाठयित्वा तत्र प्राचां देशे उदीचां किं रूपं तानि रूपाणि भिन्न भिन्न प्रसंगान् आदाय विकल्पान् चिन्त्य तानि स्वीकरोति। अर्थात तादृश व्याप्तिम् आदाय सः चलति आचार्य। अर्थात इदानीं तस्मिन् विषये चलति एकम् उदाहरणं, कथं पाणिनेः वैशिष्ट्यं कथम् आगच्छति, कथं इदानीं जर्मनी देशे एकं शोधकार्यं चलति यत् हाउ मच पाणिनि यूज्ड द इंटेलेक्ट ऑफ द कॉमन पीपल। यथा उदाहरणं कालाध्वनोः अत्यंत संयोगे कालाध्वनोः इति द्वितीया विभक्ति भवेत्। तर्हि अत्यंत संयोगः कः इति पाणिनिः एक्सप्लेन न करोति। साक्षात् कारणं किं, सः अवगच्छति तस्य पुरतः विद्यमानः छात्रः वा ग्रहीता वा सः तद्विषये अभिज्ञः अस्ति। अत्यंत संयोगः पुनः व्याख्येयः नास्ति। किमर्थं व्याख्यः नास्ति? यः आचार्यः टी संज्ञां विदधाति, भू संज्ञां करोति, तस्य परिष्कारं करोति, तरतमपो घ इति घ संज्ञां करोति, तादृश संज्ञा विधान काले एकैकम् अपि परिभाषां परिष्करोति। सः आचार्यः एतादृश अपवर्गे तृतीया। अपवर्गः नाम किम् इति अपवर्ग विषये स्पष्ट परिभाषां न कल्पयति। कारणं जनः तस्य पुरतः विद्यमानः यः व्याकरणशास्त्र अध्येता ग्रहीता अस्ति, सः तथा जानीयात् इति तस्य ज्ञानम् आसीत्। अर्थात् इदानीं जनानां ज्ञानस्य उपयोगं कृत्वा शास्त्र निर्माणं, केवलं शास्त्र निर्माणं नाम संपूर्ण व्यवस्था पाणिनीय व्यवस्था, संज्ञा प्रत्याहारः परिभाषा विधिः नियमः उत्सर्गः अपवादः बाध्यबाधकता असिद्धता सिद्धता इति सर्व व्यवस्था तो पाणिनीय व्यवस्था। किन्तु तत्र जहाँ जे विषयाः कथिताः सन्ति ते तद् गोत्रापत्यं गोत्र विषये वदति, किन्तु एषः क्रमः आसीत् जनानां ज्ञानस्य उपयोगः अपि कृतः। तर्हि किं ज्ञानं जनानां ज्ञानम् अर्थात् ग्रहीतॄणां ज्ञानं कथम् उपयुक्तं तादृश विषये अपि इदानीं शोधकार्यं चलति। तथा हाउ मच पाणिनि हैज यूज्ड द इंटेलेक्ट ऑफ कॉमन पीपल तद्विषये अपि शोधकार्यं चलति इति एषः एकः विषयः। इदानीं प्राचीनत्व विषये वयं वदामः। प्राचीनत्वं नाम यदा एका अष्टाध्यायी परंपरा अष्टाध्यायी क्रमेण पाठः आसीत्, तत्र एकः क्रमः एकः विधिः एका रीतिः, तत्र सा रीतिः सर्वथा स्वीकरणीया। यथा मन्दिरं प्रवेष्टुकामः कश्चित् जनः आदौ पादरक्षां बहिः करोति, हस्त प्रक्षालनं करोति, पाद प्रक्षालनं करोति, पुष्पाणि आहरति, तदनन्तरं प्रविशति। तद्वत् पाणिनीय प्रवेशाय पाणिनीय तन्त्रे प्रवेशात् प्राक् तस्य रीति विज्ञाय कश्चित् प्रविशति चेत् सः सम्यक् तद्विषये प्रवेष्टुं ज्ञातुं पुनः तत् प्रयोक्तुं सम्यक् सिद्धः भवितुम् अर्हति। अर्थात् का अनुवृत्तिः कः अधिकारः पुनः सिद्ध असिद्ध व्यवस्था कीदृशी भवति। इदानीं सपादसप्ताध्यायी इदानीं त्रिपादी इति एतादृश व्यवस्थां पाणिनीय तंत्र विषये केवलं कारण एषा व्यवस्था पाणिनीय व्यवस्था तस्मिन् तंत्रे प्रवेशः करणीयः चेत् एषः एते विषयाः ज्ञातव्याः। अन्यथा तादृश सिद्धाः ये प्रसंगाः यानि सूत्राणि यः क्रमः तेषां अवबोधने कष्टं स्यात्। अतः एषः क्रमः बहु सुचारुरीत्या वर्षाणि यावत् प्रचलितानि। किञ्च पाणिनिः पूर्णतः पूर्णः आसीत् तथा न। पाणिनि तस्मिन् समये यत्किमपि आसीत् पुरतः या भाषा आसीत् यः व्यवहारः आसीत् भाषायाम् इत्युक्त्वा तादृश व्यवहारः तत्रापि बहुविध तत्र साङ्गोपाङ्गाः वेदाः तेषां शाखाः ब्राह्मणः उपनिषदः कल्पः ज्योतिषः इतिहासः कोशः विविध कलात्मक ग्रन्थाः एतेषामपि ज्ञानं सर्वम् आहृत्य
तेषां तेषां तत्र संकलनं सर्वं मनसि निधाय एव एतद् व्याकरणं प्रसृतम्। तत्र एका रीतिः प्रसृता, अर्थात् एवं क्रमेण एव पठनीयं, तादृश रीति ज्ञानम् अपेक्षितम् आसीत्। पाणिनेः अनन्तरम् आचार्य कात्यायनः आगतः। किमर्थं नाम तस्मिन् समये पुनः आगतं यद् विस्मृतम् अदृष्टं वा सूत्रकारेण तत् स्फुटम् वाक्यकारो ब्रवीत्येव तेन अदृष्टं च भाष्यकृत् एवं क्रमः मुनित्रयम् इति एकः क्रमः चालितः। कारणं सकन्त्वादिषु पररूपं वाच्यम् इति उक्त्वा तस्य पोषणम् उक्तानुक्त दुरुक्तानां चिन्ता यत्र प्रवर्तते तं ग्रन्थं वार्तिकं प्राहुर्वार्तिकज्ञा विचक्षणाः। केचन प्रसंगाः इतोपि संकलनीयाः, इतोपि योजनीयाः, इतोपि त्याज्याः अथवा योजनीयाः इति एतत् सर्वं ये योजयन्ति तेऽपि पाणिनीयः जातः। पाणिनीय तन्त्रम् आश्रित्य, तन्त्रं नाम एका रीतिः विशिष्टा रीतिः, अनुवृत्ति अधिकार पुनः सिद्धासिद्ध व्यवस्था मुखेन एव प्रवर्तनीयम्। अनुबन्धानां ये प्रसंगाः, अनुबन्धानां यद् महत्त्वं तादृशं महत्त्वं परिकल्प्य एव यदा केलिमर उपसंख्यानम् इति एकं वार्तिकं परिकल्पयति आचार्य कात्यायनः वार्तिके, तस्मिन् समये केलिमर प्रत्ययस्य कित्वमपि कल्पयति। कित्वं कल्पयति नाम कित्वकारणेन तत्र गुणनिषेधः भवेत्। किङ् इति चेति भिदे लिमाः इति प्रसंगे गुणनिषेधः भवेत्। अर्थात् पाणिनीय तन्त्रं पाणिनीय व्यवस्थामेव उपकल्प्य मनसि निधाय तादृश प्रत्यय कल्पनामपि सः कृतवान्। स स्वतन्त्ररूपेण प्रत्ययं योजितवान्, किन्तु प्रत्ययस्य प्रयोग विषये पाणिनीय तन्त्रस्य एव ग्रहणं तस्येन कृतम्। अतः तदपि पाणिनीयं वयं वदामः। अतः मुनित्रयम् उच्यते। पुनः भाष्यकारेण अपि व्याख्यानतो विशेष प्रतिपत्तिर्हि सन्देहात् अलक्षणम्, अर्थात् तस्मिन् समये अपि व्याख्यानस्य आवश्यकता आपतिता, अर्थात् परिष्कारार्थं विशेष परिस्फुटतायाः कृते तस्य व्याख्यानस्य आवश्यकता। यथोदेशं संज्ञापरिभाषो प्रवृत्ति विषये अपि एकः प्रसंगः कश्चित् कथं भवेत्, पुनः कार्यकालत्वं कथं भवेत्, तादृश विषय विमर्शः अपि अपेक्षितः आसीत्। अर्थात् सूत्रकारः यद्यपि स्वपक्षतः सर्वं किमपि स्पष्टतया उल्लिखितवान्, किन्तु उत्तरकाले तत्तत् योजनं, तत्तत् व्याख्यानं, तत्तत् परिभाषाकरणमपि अपेक्षितं जातम्। अतः मुनित्रयम् इति त्रिमुनि व्याकरणम् इति अस्माभिः उच्यते। अर्थात् पाणिनीयं नाम केवलं पाणिनेः सूत्राणि न, पाणिनेः सूत्राणि आश्रित्य रचितानि वार्तिकानि, तदाश्रित्य भाष्यम् अपि पाणिनीयम् इति उच्यते। कारणं तैः किं कृतम्, उत्तरकाले महर्षि कात्यायनेन महर्षि पतञ्जलिना पाणिनीय तन्त्रमेव आश्रित्य तत्किमपि चर्चितं, यः विमर्शः। कारणं महत्या श्रद्धया आचार्यः पतञ्जलिः वदति न एकेनापि वर्णेन निरर्थकेन भवितुम् अर्हति, किं पुनर्यथा शब्देन एकः अपि वर्णः निरर्थकः नास्ति। यद्यपि अपादान संज्ञा विवक्षा समये विमर्श समये स वदति अपादानं ध्रुवम् अपादानम् इति एतेन सूत्रेण एव सर्वं भुवः प्रभवः जनिकर्तुः प्रकृतिः, तादृश सूत्रेषु अपि ध्रुवत्वं दृश्यते, अपायः अपि दृश्यते, भुवः हिमवतः गंगा प्रभवति, तादृश प्रसंगे अपि ध्रुवत्वम् अपायः अपाये ध्रुवत्वम् अपि दृश्यते। अर्थात् तत्रापि एकेन सूत्रेण ध्रुवम् अपाय अपादानम् इति सूत्रेण भुवः प्रभवः इत्यस्य अन्तर्भावः भवितुम् अर्हति, जनिकर्तुः प्रकृतिः भवितुम् अर्हति। तथापि एतानि सूत्राणि किमर्थम् एता पुनः अपादानविषये किमर्थं नाम प्रपञ्चार्थं स्पष्टार्थम् अधिक विमर्शः भवति चेत् अधिक विषयाः स्पष्टाः भवन्ति इति महाभाष्यकारस्य तात्पर्यम्। इदानीं कालक्रमेण समयस्य न्यूनता कारणेन किञ्चित् संक्षेपं पुनः विषयं किं अस्माभिः करणीयम् इति एतस्मिन् विषये किञ्चित् वक्तुकामः। नव्य व्याकरणं किमर्थम् आगतं वयं जानीमः एव। यथा पूर्ण प्रायः उपचतुस्सहस्रं सूत्राणि, पुनः सवार्तिकं, सभाष्यं,
संपूर्ण सूत्रं पठनीयं पठित्वा एव 12 वर्षाणि व्याकरणम् अधीयते स्म। तादृश परम्पराम् आश्रित्य चलित्वा अपि प्रयोग विषये, समास विषये, संधि विषये भिन्न भिन्न प्रयोगं उद्दिश्य प्रवृत्ति काले काठिन्यम् आपतितम्। अतः किंच काठिन्यस्य अपरमपि कारणं, कारण गते काले प्रवृत्ते काले संस्कृतस्य स्थाने प्राकृतम्, अपभ्रंशः इति अनेक एताः भाषाः उद्भूताः। केवलं संस्कृतं शिष्टानां कृते, केषाञ्चन कृते अथवा सर्वेषां कृते भाषा अभूत्वा केवलं केषाञ्चन कृते जाता। अतः तद्विषयकम् आश्रित्य भाषां, संस्कृत भाषाम् आश्रित्य तद् व्याकरणं प्रसिद्धम् आसीत्। तद् व्याकरणं तया रीत्या प्राचीनत्वं नाम तया रीत्या प्राणिनीय रीत्या पठितुं तादृश अवसरः न्यूनतां गतः। अतः प्रयोग प्रक्रिया केवलं कस्यचित् कृते देवः अयं देवोऽयम् इति प्रयोगः अपेक्षितः चेत् तादृश प्रयोगः त्वरितं कथं ज्ञातुं शक्यते, केन उपायेन इति एतेन कारणेन एषा प्रक्रियाभागः, प्रक्रिया प्रमुख शैली उद्भूता। यद्यपि सा शैली अपि, सा रीतिः संपूर्ण पाणिनीय तन्त्रम् आश्रित्य एव प्रवर्तिता। तत्र रूपावतारः, बौद्धभिक्षोः धर्मकीर्तेः रूपावतारः आगतः। यद्यपि तत् पूर्णं नासीत्, पूर्णसूत्राणि सर्वाणि सूत्राणि न आसन्। तदनन्तरं प्रक्रियाकौमुद्यां श्री रामचन्द्राचार्येण प्रायः 2,500 सूत्राणि स्वीकृतवान्, किन्तु तत्र पूर्णसूत्राणि न आसन्। सर्वतः प्रसिद्धः सिद्धान्तकौमुदी श्रीमद्भट्टोजीदीक्षितः आचार्यः, सः वस्तुतः महाराष्ट्रियः, किन्तु काश्यामेव वसित्वा एव एतत् न केवलं सोऽपि महान् विद्वान्, महान् शोधसंशोधनकर्ता, बहु किमपि संशोधनं विविच्य एकमपि सूत्रं न त्यक्तवान्, सर्वाणि सूत्राणि स्वीकृतवान्। तत्र पुनः तेन पाणिनीय क्रमम् आश्रित्य शब्दकौस्तुभः अपि निर्मितः। महान् तथा आसीत् वैयाकरणः। तर्हि किन्तु प्रक्रियाम् आश्रित्य सः ग्रन्थं लिखति। तस्मिन् समकाले प्रायः वरदराजः लघुसिद्धान्तकौमुदीं पुनः मध्यसिद्धान्तकौमुदीं लिखति। किन्तु उभयमपि स्थानम्, उभयत्रापि सिद्धान्तकौमुद्यां किञ्च लघुसिद्धान्तकौमुद्यां ते वदन्ति, आदौ सिद्धान्तकौमुद्यां मङ्गलाचरणं वयं पश्यामः, मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अर्थात् मुनित्रयं नमस्कृत्य एव, मुनित्रयम् आश्रित्य एव, मुनित्रयस्य वचनम् आश्रित्य तमेव क्रमं, तामेव रीतिम् आश्रित्य मया एषा सिद्धान्तकौमुदी विरच्यते इति सा वदति। तद्वत् लघुसिद्धान्तकौमुदीकारः आचार्य वरदराजः वदति, शुद्धां गुण्यां करोमि अहं पाणिनीय प्रवेशाय। लघुसिद्धान्तकौमुदी मम उद्देशः, लक्ष्यमस्ति पाणिनीय प्रवेशः। अतः पाणिनेः इदं पाणिनीयम्, पाणिनीय व्यवस्था जा अस्ति, पाणिनीयं ज्ञानं यदस्ति, पाणिनीयं जो लक्ष्यम् अस्ति, तस्मिन् प्रवेशाय, तस्मिन् प्रसंगे, तस्मिन् तत् लक्ष्य पूर्तये एव एषा लघुसिद्धान्तकौमुदी मया विरच्यते। स न लिखति यत् सम्पूर्णं पुरातनं त्यक्तव्यं, नावीन्यं स्वीकरणीयं, तथा नास्ति। नवीनता नाम एषा प्रक्रियामुखी शैली अस्ति। किन्तु कोऽपि जनः पाणिनीय व्यवस्थाम् अज्ञात्वा यदि प्रविशति तर्हि तस्य कष्टमेव। कष्टस्य उदाहरणं वदामि। किमर्थं कष्टं नाम कथं कष्टम् आगच्छति कुत्र, किं जातं, नव्य व्याकरण शैल्यां प्रचलिते क्रमे यः पाणिनेः क्रमः आसीत्, अनुवृत्ति अधिकारादि क्रमः, सः प्रयोगः सम्यक् न ज्ञायते तर्हि कष्टं नाम, यथा उदाहरणमस्ति अकथितञ्च सूत्रस्य वृत्तिः लिखिता सिद्धान्तकौमुदीकारेण। वृत्तिः सम्पूर्ण पाणिनीय व्यवस्थाम् आश्रित्य लिखिता। तत्र लिखितमस्ति अपादानादि कारक विशेषैः अविवक्षितम्। अपादानादि कारक विशेषैः। किमर्थम् अपादानादि इति? यद्यपि सिद्धान्तकौमुद्यां प्रथमा विभक्ति, प्रथमा द्वितीया तृतीया इति क्रमेण एषः क्रमः, कारक क्रमः अपि कर्तृ कर्म करण इति रूपेण चलति, किन्तु अकथितं च सूत्रे सः लिखति अपादानादि कारक विशेषैः।
किमर्थम् अपादानादि कारक विशेषः नाम तत्र कारके इति अधिकारसूत्रे तद अधिकारसूत्रस्य अंतर्गतं प्रथमं कारकम् अपादानं ध्रुवोपायपादानम् अपादानतः आरभ्य कर्तृकारकं यावत् प्रवृत्तिः भवति एषः क्रमः चलति। अतः तां रीतिं तम् आधारम् आश्रित्य एव सः प्रवर्तते। लिखति अपादानादि कारकैः अविवक्षितम्। इदानीं नव्य व्याकरणे सामान्यतः यदि एवं सामान्यतः क्रियते एवं तत् भाषान्तरेण अनुवादं कृत्वा एवं वदन्ति ये अपादान का आदि कारक से अविवक्षित हो जाए तो इसमें कर्म संज्ञा हो जाएगी तथा किमपि उक्तये चालयन्ति तत्र एव त्रुटिः भवति। कारणं सम्पूर्णं नव्य व्याकरण नाम्ना प्रथितम् एतत् शास्त्रं सम्पूर्णतया प्राचीन तंत्रं शैलीं तामेव रीतिम् आश्रित्य चलति। अभिज्ञः जनाः एव पूर्णरीत्या सम्यक् रीत्या नव्य व्याकरणेषु प्रवृत्ताः भवन्ति चेत् ते सफलाः भवन्ति। अन्यथा पदे पदे महती भ्रान्तिः महान् सन्देहः बहु किमपि तर्कः किञ्चित् तस्मिन् विषये शास्त्रार्थः प्रवर्तते एव सन्देहः प्रवर्तते। उदाहरणम् अन्यं यथा प्रथमं हलन्त्यम् इति सूत्रम् अस्माभिः सिद्धान्तकौमुद्यां हलन्त्यम् इति सूत्रं पठ्यते किन्तु तेन सूत्रेण इत् संज्ञा विधीयते। इदानीम् इत् संज्ञाः एकः क्रमः उपदेशे अनुनासिक इत् संज्ञा तत्र प्रथमाध्यायस्य तृतीयपादस्य द्वितीयं सूत्रम् एतत् तत्र इत् एकवारं कथ्यते। ततः परम् इत् सूत्राणि 7 सन्ति। हलन्त्यम् न विभक्तौ तुस्मः आदिर्निङ् टुडवः सः प्रत्ययस्य चोटु लश क्वत्तद्धिते इति सूत्राणाम् अनन्तरं तस्य लोपः अर्थात् उपदेशे अनुनासिक इति सूत्रतः आरभ्य तस्य लोपः यावत् इति सूत्रं यावत् एकः क्रमः। तर्हि नव्य व्याकरणं ये पठन्ति पाठयन्ति अध्यापकाः छात्राः इत् प्रसंगे इत् प्रकरणम् एकत्र अस्ति इति तेषां बोधः भवेत् चेत् संपूर्णः लाभः भवति। अन्यथा भिन्न भिन्न स्थले आदिर्निङ् टुडवः धातु प्रकरणे कथितः अस्ति एतत् सूत्रं पुनः सः प्रत्ययस्य अन्यत्र कथितम् अस्ति पुनः चूटु इति लसक्वत्तधिते इति अदन्त पुंलिङ्ग प्रकरणे कथितम् अस्ति। तत्तत् प्रकरणे तां वृत्तिं रटित्वा अपि पूर्णतः एतादृशीं शैलीं अनभिज्ञाय यदि प्रवृत्तिः भवति तर्हि महान् क्लेशः भवति। एतस्मिन् विषये उत्तरकाले ब्रह्मदत्त जिज्ञासु महोदयः पट्लिपुत्रे आचार्य हरिशंकर पाण्डे महोदयः अथवा पुनः एते पाणिनीय काश्यां पाणिनी कन्या पाठशाला महाविद्यालये ते आचार्याः ते पाणिनीय क्रमं पुनः प्रशंसन्ति पाणिनीय क्रमम् आदाय चलनीयमिति वदन्ति। मम कथनं नाम पाणिनीय क्रमः इदानीं तेषां कथनात् परमपि संपूर्ण काश्यां न केवलं काश्यां प्रायः सर्वत्र नव्य व्याकरण रीत्या सिद्धांत कौमुदी रीत्या प्रकरणम् आश्रित्य पाठनं चलति। किन्तु तत्र यथा केषुचित् विषयेषु संपूर्णतया एकः क्रमः अस्ति एव तथा णत्व प्रसंगे अष्टमाध्यायस्य चतुर्थपादस्य सूत्राणि नसाभ्यां नोण समानपदिति आदाय ततः परं सूत्राणि णत्व साधकानि सन्ति। साधकानि अपि निषेध सूत्राणि अपि समकालं चलति। तर्हि तत्र णत्व व्यवस्था एकत्र चलति षत्व व्यवस्था अपि एकत्र चलति। आत्मनेपद विषये अपि तत्र अनुदात्तङ्गिता आत्मनेपदम् इति एक प्रथम उत्सर्ग सूत्रम् उक्त्वा ततः परं पूर्ण आत्मनेपदं प्रकरणम् आचार्यः पाणिनिः वदति। संपूर्ण सूत्राणि आत्मनेपद प्रकरणार्थम् उद्दिष्टानि सन्ति। अनन्तरं शेषात् कर्तरि परस्मैपदम् शेष व्यवस्था अर्थात् संपूर्ण प्रसंगः उक्तः। धातुषु आत्मनेपदिनः धातवः अधिक संख्यकाः अतः तत् शुचिकटाः न्यायेन आचार्येण आदौ आत्मनेपद सूत्राणि विहितानि। आत्मनेपद सूत्र विधान काले अपि आदौ उत्सर्ग सूत्रम् उक्त्वा ततः परम् अपवाद सूत्राणि उक्तानि यथा आङ्गो हम जम यमः नः इत्यादि सूत्राणि उक्तानि।
तथा परम संपूर्ण आत्मनेपद प्रकरणात् परम शेषात् कर्तरि परस्मै पदम् इति वदति। अर्थात् पाणिनीय व्यवस्था यदि ज्ञायते तर्हि अस्माकं कार्यं सरलं भवति इति कथनस्य अभिप्रायः। नव्य व्याकरण यदि किं जातम् इदानीं सः एषः भीमसेन शास्त्री महोदयः अपि लिखति नवीन व्याकरण पाठन काले आचार्याः पूर्ण अष्टाध्यायीं न स्मरन्ति। अष्टाध्यायी स्मृतिपथे नास्ति, अभ्यासे नास्ति। भवतु नाम अभ्यासे नास्ति चेत् अपि निकटे पार्श्वे अष्टाध्यायी भवेत्। इदानीं तद्दृष्ट्वा एव प्रवृत्ति भवति चेत् तर्हि तत्सः विषयः सरलः भवति। इदानीम् अपरम् उदाहरणं वदामि। उदाहरणं तथा अस्ति अतो दीर्घो यङि सप्तमाध्यायस्य तृतीयपादस्य एकोत्तर एकशततमं सूत्रम्। अतो दीर्घो यङि एषः प्रसङ्गः आगच्छति सिद्धान्तकौमुद्यां भवामि अदन्त अङ्गस्य दीर्घः भवति यङादौ सति। यङ प्रत्याहारे म आगच्छति, अतः मिप् भवति चेत् भवामि भवामि इति भवति। तत्सूत्रं तत्र लिखितम् अस्ति सिद्धान्तकौमुद्याम्। इदानीं सुपि च ततः परं सुपि च सूत्रम् अस्ति। सुपि च इति सूत्रेण दीर्घः भवति रामाभ्यां, रामाय अत्र दीर्घः भवति। सुपि च ततः परमेव सूत्रम्। इदानीं सुपि च सूत्रं कुत्र अस्ति रामाय, राम शब्द रूपसिद्धि काले। ततः परम भवति बहुवचने झल्येत्। बहुवचने इदानीं बहुवचनं भवति चेत् पुनः झलादि भवति चेत् पुनः अकारस्य स्थाने दीर्घः न भूत्वा एत् भविष्यति रामेभ्यः, रामेषु। ततः परं भवति ओषि च। ओषि ओष् भवति चेत् ओषि च नाम तत्र एत् भविष्यति तथा रामयोः, राम ओषि ओस् अर्थात् षष्ठी विभक्तौ सप्तमी विभक्तौ द्विवचने ओस् भवति चेत् अकारान्त अङ्गस्य ए स्थाने एकारः भवति रामयोः इति। एषः क्रमः यदि पुरतः नास्ति, इदानीं यः कश्चित् सुपि च इति सूत्रे केवलं पठति अतोऽङ्गस्य दीर्घः स्यात् जङ्यादौ सुपि वृत्तिं पठति, वृत्तेः अर्थं जानाति, वृत्तेः अर्थं घटित्वा प्रयोगं करोति, किन्तु तस्य अतः अतो दीर्घः इति कुतः आयातः एषः प्रसङ्गः इति तस्य मनसि कदापि न आयाति। एतेन कारणेन वारं वारं सुपि च इति प्रसङ्गः भिन्नः, अतो दीर्घो जङि इति प्रसङ्गः भिन्नः। भिन्न भिन्न प्रसङ्गे भिन्न भिन्न रटनं, भिन्न भिन्न वृत्ति रटनं करणीयं भवति। यदि एकवारम् एतादृशः क्रमः तेन ज्ञायेत तर्हि तस्य कार्यं सुकरं पुनः सफलम् अपि भवेत्। अतः वर्तमान काले नव्य व्याकरणं नाम केवलं प्रकरणादिगतं। प्रकरणेषु अपि तद्धित प्रकरणं पश्यामः सर्वविध प्रसङ्गाः शैक्षिकादयः सर्वेपि एकस्मिन् क्रमे एव सन्ति। तस्य अधिकार इदानीं ज्ञाप्रातिपदिकात् इति चतुर्थाध्यायस्य प्रथम पादे अस्ति। ततः आरभ्य पुनः सुप् प्रथमं सुपः आगच्छन्ति, ततः स्त्रियाम् इति अधिकारे अजातष्टाप् इति आगच्छन्ति, ततः तद्धिताः सन्ति। पाणिनेः एका व्यवस्था अस्ति। यावत् शक्यं यावत् अधिकं पाणिनीय व्यवस्थां वयम् अवगच्छामः। अहमपि कदाचित् गुरूणां पार्श्वतः नव्य व्याकरण इत्यादि पठितवान्, किन्तु इदानीम् अवगमनं भवति पाणिनीय व्यवस्थाम् अवगत्य कश्चित् पठति, अर्थात् अष्टाध्याय्याः क्रमः पुनः तत्रापि पूर्वत्रा सिद्धम् इति क्रमः। पूर्वत्रा सिद्धं नाम तत्र त्रिपाद्याम् अपि पूर्वं प्रति केवलम् अस्माभिः रटनं क्रियते, पूर्वं प्रति परं शास्त्रम् असिद्धं। कुत्र असिद्ध व्यवस्था भवति? अङ्गाधिकारः कथं चलति? यत् भसंज्ञा पदसंज्ञयोः कथं क्रीडा चलति? क्रीडा कथं नाम इदानीं यत् स्वादिष्व सर्वनाम स्थाने इति पदसंज्ञा भवति, तत्र यकारादिः अजादिः प्रत्ययः भवति चेत् भसंज्ञा भवति। आकडारात् एका संज्ञा इति एका संज्ञा करणीया भवति। का संज्ञा भवेत्? कथं भवेत् भसंज्ञा? तसो मत्वर्थे इत्यत्र तत्र भसंज्ञा प्रवर्तते।
तसौ तत् भसंज्ञा में भसंज्ञा प्रसंगे तत् सूत्रम् अस्ति। तथा विद्युत्वान् मतु प्रत्यय सति तत्र भसंज्ञा भवति, अतः तत्र पुनः एवं न भवति झयः इति सूत्रमस्ति, तत्र पुनः भसंज्ञा भवति। एतेन कारणेन पदत्वं नायाति चेत् पुनः तत्र झलां जसन्ते इति जस्तुं न भवति। अर्थात् एतत् सर्वं भसंज्ञा भवति तस्मुत्तर्थे। तर्हि एतत् सर्वं तत् स्थाने भसंज्ञा प्रसंगे पदसंज्ञा प्रसंगे उभयोः प्रसंगः भवति। यथा इदानीं यदा वयं पठामः कथं भवति, मनःशब्दः अस्ति, मनः मनसि मनांसि, तो मनः मनसि मनांसि, किन्तु भसंज्ञा भवति कुत्र, अजादो प्रत्यय परे, मनसा, ता भवति मनसा, एङे भवति मनसे, नसि भवति मनसः, नस् भवति मनसः, ओस् भवति मनसोः, आम् भवति मनसाम्, ङि भवति मनसि मनसोः, किन्तु तत्र पदसंज्ञा भवति मनोभ्यां, मनोभिः, मनोभ्यः, मनःसु, तत्र पदसंज्ञा इति एकस्मिन् चक्रे एव भ पदयोः या क्रीडा चलति। एतादृश यद्यपि अदन्त पुंलिंग शब्देषु अदन्त शब्देषु तादृश भेदः साक्षात् अवगन्तुं कठिनं भवति, किन्तु भेदः कठिनः भवति, किन्तु व्यञ्जनान्त शब्देषु तथा सम्यक्तया अवगन्तुं शक्यते। वेधा वेदसो वेदसः, वेदसं वेदसो वेधसः, सस् प्रत्यय सस् विभक्तेः आरभ्य वेधसा वेदोभ्याम् अस्माभिः किं पाठ्यते, वेधसा वेदोभ्याम्, वेधसा तृतीया एकवचने, वेदोभ्याम् द्विवचने, वेदोभिः बहुवचने। तर्हि तत्र किं जातं, वेधसा इत्यस्य स्वभावः भिन्नः, तत्र भसंज्ञा कारणेन वेधसा, तत्र अस्ति पूर्वं भसंज्ञा भवति, एतेन कारणेन तस्य लोपः किमपि न परिवर्तनं न भवति, ऋतौ न भवति, किमपि न भवति। अतः किं करणीयं नाम षष्ठः आरभ्य वेधसः, ता वेधसा, ङे वेधसे, नसि वेधसः, नस् वेधसः, नो ओस् वेधसोः, आम् वेधसाम्, ङि वेधसि, ओस् वेधसोः इति एकः क्रमः। द्वितीयः क्रमः पदानां पदसंज्ञा, वेदोभ्याम् पदसंज्ञा कारणेन ससौ स्वरूः रुत्वं भवति, पुनः उत्तम भवति, गुणः भवति, वेदोभ्याम् वेदोभिः, वेदोभ्याम् वेदोभ्यः, वेदोभ्याम् वेदोभ्यः, पुनः वेधस्सु सप्तमी बहुवचने तत्रापि पदसंज्ञा भवति। अर्थात् भ पदयोः या क्रीडा चलति, पाणिनेः व्यवस्थाम् आश्रित्य तादृशबोधः एकवारं कार्यते चेत् पुनः सः विषयः सुकरः भवति। एषः क्रमः, अर्थात् नव्य व्याकरण क्रमः संपूर्ण विच्युतः क्रमः न। परमश्रद्धया यद्यपि बहु ते प्रकरणानि तैः कृतानि, संज्ञा प्रकरणं, परिभाषा प्रकरणं, किं संज्ञा प्रकरणे सर्वाणि संज्ञासूत्राणि सन्ति वा? न सन्ति एव। संज्ञा सर्वाः कृदतिङ्, तो कृदतिङ् इति कृत् प्रकरणे तस्मिन् प्रसंगे कथितं, धातोः इति अधिकारः भिन्न प्रसंगे कथितः। अर्थात् प्रसंग भिन्न भेद कारणेन तत्र बुद्धि प्रवेश विषये बहु कष्टं भवति। अतः एकवारं प्रसंगः आगच्छति धातोः, यदि धातोः प्रसंगः आगतः तत्र धातोः पुनः कृदतिङ्, तत्र पदं सप्तमीस्थं, ततः परं तव्यतः नियरः, धातोः इति अधिकारात् परं के प्रत्ययः आगच्छन्ति, कथं कृत् प्रत्ययः आगच्छन्ति, कृत् प्रत्ययः कः इति तादृश प्रसंगः आगच्छति चेत् तस्मिन् समये अष्टाध्याय्याः का व्यवस्था, सा व्यवस्था आदौ बोध्यते चेत् तस्य छात्रस्य ग्रहीतुः सम्यक् प्रवेशः सुकरः भविष्यति। अतः प्राचीनं स्वयमेव ते परमश्रद्धया मुनित्रयं नमस्कृत्य अथवा पाणिनीय प्रवेशाय लिखितवन्तः, यद्यपि प्रक्रियाक्रमम् आदृतवन्तः, प्रसारितवन्तः। स्वजीवन काले श्री भट्टोजी दीक्षितः परम यशस्वी अभवत्। एतेन कारणं सः महान् संशोधकः आसीत्। एकैकमपि बिन्दुं सः स्वीकरोति, एकैकं प्रसङ्गमपि स्वीकरोति, कमपि प्रसङ्गं न त्यजति, न जहाति एव। परिभाषा भवतु,
पुनः अधिकारः भवतु, पुनः अनुबन्धानां विषये भवतु, सर्वविध प्रसङ्गं स्वीकरोति। यद्यपि प्रसङ्ग भिन्न भिन्न प्रकरणानां कल्पना भवति। उत्तरकाले नवीनः अपि इदानीमपि यथा पुष्पदीक्षिता महोदया सा तस्या दृष्टिः भवति नव्य सिद्धान्त कौमुदी इति सा तस्य पुस्तकम् आगतमस्ति। तत्र कथनं नाम उदाहरणं भू इत्यस्य अनन्तरं एधातुः पाठनं किमर्थं? भू यद्यपि गण धातुपाठे लिखितम् अस्ति, किन्तु भू एध इत्ययोः इति अनयोः स्वभावः भिन्नः। इदानीं पाणिनेः कथं क्रमः चलति? अन्तिमवर्णम् आदाय पुनः उपधावर्णम् आदाय चलति। तथा इदुपध अदुपध उदुपध ऐसा क्रमः, अथवा इकारान्त उकारान्त ओकारान्त ऐसा क्रमः। तत्र अदुपध भवति चेत् अदुपधायाः इति वृद्धिः भविष्यति। तादृशक्रमः भवति चेत् का हानिः? एकः क्रमः। द्वितीयः लट् लकारात् परं लिट् लकारः कथं पाठ्यते? तत् सा वदति। इदानीं स अपि नव्यव्याकरणम् आश्रित्य सम्पूर्णं पाणिनीयतन्त्रम् आश्रित्य वदति। तस्य कथनं नाम तत्र तर्कः अस्ति। कथं नाम सर्वविध गणव्यवस्था केवलं लट् लोट् लङ् विधिलिङ् इति एतेषु चतुर्षु लकारेषु प्रवर्तते। इतरेषु लकारेषु तु भिन्न भिन्न तथा नास्ति। अतः लट् अनन्तरं लिट् लकारः किमर्थं पाठ्यते? सिद्धान्तकौमुदीकारः किमर्थं कृतवान्? अकारादिक्रमः लट् लिट् लुट् लिट् लोट् इति क्रमः किमर्थम् आदृतः? लट् इत्यस्य स्वभावः भिन्नः, लिट् लकारस्य स्वभावः भिन्नः। एषः सार्वधातुकलकारः, एषः अर्धधातुकलकारः। एकः छात्रः कदाचित् लट् लकारं पठति, पुनः लुट् पठति, पुनः लिट् पठति, पुनः लोट् लकारम् आगच्छति, लोट् लकारे पुनः तदेव पुनः सार्वधातुकलकारः आगच्छति। अर्थात् कश्चित् पठति चेत् तर्हि पठति पठतु अपठत् पठेत् एषि एकः क्रमः गणव्यवस्था तत्रैव अस्ति। गणव्यवस्था सब सन इत्यादि गणव्यवस्था तु केवलं सार्वधातुकलकारेषु अस्ति। अन्यथा भूधातु भविष्यति, पठधातु पठिष्यति, चोरधातु चोरयिष्यति, हुधातु होष्यति, जष्यति इति सर्वविध यदि लिट् लकारः समानः एव चलति प्रायः। केवलं तत्र इट् अनिट् व्यवस्था एव अस्ति। इट् सेट् सेट् अनिट् बेट् इति व्यवस्था चलति केवलम्। अर्थात् तेन तया रीत्या किमर्थं न विचारः क्रियते? अर्थात् एते अपि विचाराः अपि आगच्छन्तः सन्ति। एते अपि नवीनः वैयाकरणः, नवीनवैयाकरणदेशः। अर्थात् पाणिनीयतन्त्रम् आश्रित्य एते नवीन विचारान् उपस्थापयन्ति। एकः समापयामि। गुजराते एकः IAS अधिकारी अस्ति। सः आश्रित्य सर्वविध कल्पनां करोति। तस्य पूर्णरीत्या कथम् एतया रीत्या कथं सर्वधातुकलकाराणां पाठः करणीयः, ततः परं कथम् आर्धधातुकलकारः भवेयुः। किञ्च पुनः पाश्चात्ये किं कुर्वन्ति? पाश्चात्ये अपि ते एतादृशरीतिं संशोधनरीत्या एतादृशकं तथा भुवादि सप् तुदादिभ्यः सः सप् सब विकरणं पुनः हेलो हाँ बोलिए। हाँ तर्हि पुनः सप् श इति कः भेदः? केवलं भेदः नाम अत्र गुणः भवति, अत्र न भवति। तत् तुदति भवति, अत्र बोधति भवति। बुद्धातो बोधति, तुधातो तुदति। एषः भेदः केवलं तादृशभेदः दर्शनीयः। सप् स इत्यनयोः अन्यः कोऽपि भेदः नास्ति। अत्र तादृशभेदं परिकल्प्य एव उभयोः समानरीत्या समानसमये पाठः करणीयः। पाठः मास्तु किन्तु बोधः भवेत् इति अनयोः एतत् साधर्म्यम् अस्ति। कुत्र वैधर्म्यम् अस्ति, कुत्र भेदः, कुत्र साधर्म्यम् इति कथनीयम्। हाँ बोलिए क्या है? अभी नहीं, कल आइए। हाँ तो तर्हि एतत् करणीयम्। अर्थात् निष्कर्षतया इदानीं अस्माकं धर्मः अल्पाक्षरत्वं भवेत्। अर्थात् अधिकं किम् अर्धमात्रा लाघवेन लाघवं भवेत्। लाघवं कृत्वा वदामि, नवीनव्याकरणं प्राचीनव्याकरणस्य च्युतिः न
इति बोधः मनसि न स्यात्। नवीन व्याकरणं प्राचीन व्याकरणम् आश्रित्य एव एका रीतिः, एका व्यवस्था, जया व्यवस्थया सुकरतया सहजतया अधिकाधिक प्रयोग क्षमता वर्धेत, तदर्थमेव प्रवृत्तिः। अतः सा प्रवृत्तिः अस्माकम् अस्ति चेत् हानिः नास्ति, किन्तु तस्याः प्रवृत्तेः यः आधारः, सः आधारः पाणिनीय व्यवस्था। पाणिनीय व्यवस्था विषये यावत् शक्यं यावत् अधिकं तस्याः व्यवस्थायाः बोधः कार्यते तावत् अधिकं सहजतया पाणिनीय माननीय पुष्प दीक्षित महोदय वदति, पाणिनी जी सो सिंपल, पाणिनी जी सिंपलर। पाणिनीय व्यवस्था अस्ति, अनुबंध व्यवस्था, संज्ञाकरण व्यवस्था, सिद्धासिद्ध व्यवस्था, पुनः एतत् अंग व्यवस्था, अधिकार व्यवस्था, अंगाधिकार, भाधिकार, पदाधिकारः, एते व्यवस्था, अणत्व व्यवस्था, सत्व व्यवस्था, एताः व्यवस्थाः पाठन काले प्रसंगः आगच्छति चेत् आदौ भूमिका रूपेण संपूर्ण व्यवस्था विषये ज्ञानं कारयित्वा तदनन्तरमेव सूत्राणि पाठनीयानि। इको जाने सूत्रं पाठ्यते, संहिता ज्ञायते एव नहि, संहिता का अस्ति पुनः अतः केवलं प्रकरणं पाठ्यते इति अपेक्षया प्रकरणस्य का भूमिका, तस्य आधारः कः इति पाठ्यते चेत् एषः विषयः अधिकः ग्राह्यः। नवीन व्याकरण व्यवस्था अतीव समीचीना, संशोधन द्वारा निःसृता एषा व्यवस्था। पाणिनि भट्टोजी दीक्षितः केवलं व्याकरण न, ही वाज रिसर्चर, बहु आउटस्टैंडिंग रिसर्च वाज देयर। सो तत्र तस्य नियमनं किम् अस्ति, कुत्र आधारः, तद्विषये अपि ज्ञानं कारणीयम्। अस्तु नाम भवद्भिः मम कृते पुनः अवसरः एषः कल्पितः, यत्किमपि कथितं सर्वेषां गुरूणामेव यत् किञ्चित् भ्रष्टं तद् मदीय भ्रान्तिः। एतस्मिन् अवसरे सर्वेषां पुरतः पुनरपि धन्यवादान् विज्ञाप्य विरमामि। धन्यवादः, नमो नमः। वयं कृतकृत्याः भवतां वैदित्यपूर्ण व्याख्यानेन प्राचीनत्वं नाम एका शैली, अर्वाचीनं नाम प्रक्रियामुखी काचित् शैली वर्तते। अर्वाचीन परंपरा प्राचीन परंपराम् आश्रित्य एव प्रचलति। यद्वा भवतु, वयं कृतकृत्याः भवतां वैदुष्यपूर्ण व्याख्यानेन। इदानीम् अस्माकं आचार्याः किशोरचंद्र पाढ़ी महोदयाः अस्माभिः सह संयुक्ताः सन्ति। ते महोदयाः समीक्षां करिष्यन्ति अस्माकं व्याकरण शृङ्खलायाः यानि व्याख्यानानि सञ्जातानि, तेषां व्याख्यानानाम् अत्र समीक्षणं ते करिष्यन्ति। अतः महोदयान् अनुरुन्धे कृपया व्याख्यानं समीक्षणं कुर्वन्तु। महोदय। मूकं करोति वाचालं अंगं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमसम्माननीयाः अद्यतन कार्यक्रमस्य अध्यक्षाः कुलपतितराः आशु कवयः प्रशासकधुरीणाः आचार्याः हरेकृष्ण सत्पति महोदयाः, अद्यतन कार्यक्रमस्य मुख्याः आकर्षकाः आधारपुरुषाः सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतितराः एवं च काशी हिंदू विश्वविद्यालयस्य संस्कृत विभागस्य वरिष्ठाः आचार्याः प्रोफेसर गोपबन्धु मिश्र महोदयाः, संयोजकाः प्रोफेसर प्रशांत कुमार महला महोदयाः, प्रोफेसर बुधेश्वर षडंगी महोदयाः, उपस्थिताः विद्वांसः विदुष्यश्च। एतावत् पर्यन्तं प्रोफेसर मिश्र महोदयानां व्याख्यानम् अस्माभिः श्रुतम्। अष्टाध्याय्याः वैशिष्ट्यं वैज्ञानिकत्वं च अतीव मनोरमया शैल्या तेन उपस्थापितम्। तत्र अष्टाध्यायी ग्रन्थे कीदृशी वैज्ञानिकता वर्तते
कीदृशं सारल्यं वर्तते, कश्चन क्रमः वर्तते, एतत् सर्वम् अतीव सरलया गिरा उपस्थापितं। तत्र पाणिनि व्याकरणे क्रमद्वयं वर्तते, अष्टाध्यायी क्रमः, प्रक्रिया क्रमश्च। तो अष्टाध्यायी क्रमे कथं सारल्यम् अस्ति, एवं च प्रक्रिया क्रमे कथं काठिन्यम् अस्ति, एतदपि तैः प्रतिपादितम्। तर्हि एतदपि उक्तं, वस्तुतः प्रक्रिया क्रमे काठिन्यं नास्ति, प्रक्रिया उपयोगिनी व्यवस्था वर्तते, किन्तु यदि अष्टाध्यायी क्रमम् अधीत्य यदि प्रक्रिया ग्रन्थः अस्माभिः पठ्यते तर्हि अतीव सुकरतया ज्ञानं भविष्यति इति तेषां लक्ष्यमासीत्। तत्र समयः सञ्जातः, अतीव अस्मिन् विषये नाधिकं वच्मि। यद् व्याख्यानं प्रचलितम् आसीत् तद्विषये किमपि वक्तव्यम् इति मत्कृते निर्देशः। भवन्तः जानन्ति, व्यासश्री परिवार प्रायोजिता शतज्ञानदीप व्याख्यानमालायाः व्याकरण श्रृंखला 150 व्याख्यानतः प्रारब्धा एवं 270तमे व्याख्याने समाप्ता। व्याकरण श्रृंखलायां 22 व्याख्यानानि समायोजितानि। तत्र दरभंगा विश्वविद्यालयस्य कुलपतिना वैयाकरण अग्रगण्येन आचार्य शशिनाथ झा महोदयेन व्याख्यान श्रृंखलायाः उद्घाटनं कृतम्। सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिना वैयाकरण मूर्धन्येन आचार्य गोपबन्धु मिश्र महोदयेन समापनं विहितम्। मुखं व्याकरणं स्मृतम् इति व्याख्यानेन व्याकरण श्रृंखला प्रारब्धा। व्याकरण शास्त्रस्य प्राच्य अर्वाचीन परंपरा इति व्याख्यानेन समाप्तिर्गता। व्याकरण विषयक व्याख्यानमालायां 22 यशस्विनः वैयाकरणाः तेषां वैविध्यपूर्णं व्याख्यानं प्रदत्तवन्तः। ते सर्वे भारतवर्षस्य लब्धप्रतिष्ठाः वैयाकरणाः भवन्ति। एवं च भारतवर्षस्य सुप्रसिद्धेषु विश्वविद्यालयेषु महाविद्यालयेषु च कर्म कुर्वन्तः विराजन्ते। केन्द्रीय संस्कृत विश्वविद्यालयः दिल्ली, राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपति, यादवपुर संस्कृत विद्यालयः कोलकाता, संपूर्णानंद संस्कृत विश्वविद्यालयः वाराणसी, काशी हिंदू विश्वविद्यालयः वाराणसी, दरभंगा संस्कृत विश्वविद्यालयः दरभंगा, रामानंद संस्कृत विश्वविद्यालयः राजस्थान, विवेकानंद शोध संस्थानम कोलकाता, रामकृष्ण विद्या मंदिरम बेलूर मठ, सीताराम आदर्श संस्कृत महाविद्यालयः कोलकाता, हिमाचल विश्वविद्यालयः शिमला इत्यादिषु शिक्षानुष्ठानेषु कर्म कुर्वाणाः विद्वत्तल्लदाः आचार्याः आधारपुरुषत्वेन योगदानं कृत्वा शास्त्रचर्चां कृतवन्तः। तेषां भाषणं श्रावं वयं धन्यधन्याः कृतकृत्याः सञ्जाताः। विशेषतः शोधछात्राणां नेट परीक्षार्थीनां महान् उपकारः सञ्जातः। अवसरेऽस्मिन् तेषां नामानि विषयाश्च स्मर्यन्ते मया। सीताना पद्धा विषयः आसीत् मुखं व्याकरणं स्मृतं। राजधर मिश्रः तस्य विषयः आसीत् के.एस्. पद्मनाभः तत्पुरुष समासः, यदुभूरि शास्त्री बहुव्रीहि समासः, शिवराम भट्टः द्वन्द्व समासः, चंद्रशेखर भट्टः समासान्तः, एस.एन. मूर्ति कारकं, श्रीधर मिश्रः कृदन्त प्रत्ययः, विष्णुकान्त पाण्डेयः स्त्री प्रत्ययः, पंकज व्यासः तिङ् प्रत्ययः, परमानंद झा
तद्धित प्रत्ययाः हरे कृष्ण पटजोषी मतु प्रत्ययाः स्फुट विमर्शः प्रदीप कुमार पांडेय वृत्ति विमर्शः रमाकांत पांडेय शब्दबोध विमर्शः एनवी सुब्रमण्यम सनाद्यंत धातवः तपन शंकर भट्टाचार्य शब्द ब्रह्म वनमाली विश्वालः व्याकरण शास्त्र शोध संभावना सुधाकर मिश्र व्याकरण भाषा विज्ञानयोः अंतःसंबंधः राकेश दासः व्याकरणं संगणं च गोपबंधु मिश्रः व्याकरण शास्त्रस्य प्राच्य अर्वाचीन परंपरा इति एवं प्रकारेण तत्र विंशतिः व्याख्यानानि विहितानि अन्ते तेषां सर्वेषां कृते व्यासश्री परिवार पक्षतः मत् पक्षतः समुपस्थितानां विदुषां विदुषीणां पक्षतश्च कृतज्ञतां धन्यवादं च विनिवेदयामि। तेषां सहयोगेन कार्यक्रमोऽयं सफलः सञ्जातः। तेषां बहुमूल्यं समयं व्ययीकृत्य कष्टं सोढ्वा अस्मान् उपकृतवन्तः। अतः ते सर्वदा अस्माकं कृते स्मरणीयाः भविष्यन्ति। अतः रायगंज संस्कृत विश्वविद्यालयस्य संस्कृत विभागस्य आचार्याः प्रोफेसर प्रशांत कुमार मोहला महोदयाः प्रति रविवासरं कार्यक्रमेऽस्मिन् उपस्थाय अतिथीनां स्वागतं कृतवन्तः। अतः तेषां कृतेपि धन्यवादः कृतज्ञश्च प्रदीयते। एवं च डॉक्टर प्रियवत्त मिश्र महोदयाः अद्य न सन्ति, तथापि प्रति रविवासरम् उपस्थाय कार्यक्रमस्य संयोजनां विधाय कार्यक्रमं सञ्चालितवन्तः। अतः तेभ्यः कृतज्ञतां धन्यवादं च विनिवेदयामि। वस्तुतः कार्यक्रमोऽयं येषां मानसपुत्रः ते भवन्ति प्रोफेसर बुधेश्वर षडङ्गी महोदयाः महता कष्टेन प्रति रविवासरं कार्यक्रमोऽयं तेन समायोजितः। अधुना सारस्वत ज्ञान यज्ञः सफलतापथि अग्रेसरति। अतः तेभ्यः कृतज्ञतां धन्यवादं च वितनोमि। अन्तिमे तु ये अस्य कार्यक्रमस्य कर्णधाराः भवन्ति, येषाम् अध्यक्षेण मार्गदर्शनेन च व्याख्यानमाला इयं प्रचलति, ते भवन्ति अस्माकं समेषां मान्याः कुशलकुलपतित्वेन सर्वविदिताः सुसाहित्यिकाः आशुकवयः प्रोफेसर हरेकृष्ण सत्पथि महोदयाः बहुमूल्यं समयं व्ययीकृत्य सर्वदा समुपस्थाय सभां परिचालयन्ति। अतः तेभ्यः सश्रद्धं कार्तव्यं धन्यवादं च वितनोमि। उपस्थितानां सर्वेषां विदुषां सर्वासां विदुषीणां च कृते कृतज्ञतां धन्यवादं च प्रदाय एवं च सर्वदा कार्यक्रमस्य प्रारंभे दुर्गाचरण रथमहोदयाः मंगलाचरणं कृतवन्तः। एवं च इतिहास विभागस्य प्राध्यापकाः प्रोफेसर उमाकांत पंडा महोदयाः शान्ति मंत्र पाठनेन अस्मान् उपकृतवन्तः। अतएव तेभ्यः सर्वेभ्यः कृतज्ञतां धन्यवादं च विनिवेद्य विरमामि विस्तरात्। धन्यवाद। जय तु भारतम्। जय अत्र वयं कृतकृत्याः भवतां समीक्षां कृत्वा प्रारम्भतः इदानीं यावत् के अस्माकं वक्तारः आसन् तेषां नामानि तेषां संस्थानं विषये भवन्तः बहु सम्यक्तया अत्र उपस्थापितवन्तः इति हेतु आचार्येभ्यः
व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। यतोहि इमे कार्यव्यस्ताः सन्ति अस्माकं गुरवः, तथापि अस्माकम् आमन्त्रणं स्वीकृत्य प्रति रविवासरम् उपस्थाय अत्र समीक्षां कुर्वन्ति इति हेतोः व्यासश्री परिवार पक्षतः भूय भूय नमांसि हार्दं कृतज्ञतां व्याहरामि। अत्र इदानीम् अस्माभिः सह संयुक्ताः सन्ति आचार्याः सुकान्त कुमार सेनापति महोदयाः। इमे प्रथमतः संयुक्ताः आसन्, मध्ये कार्यव्यस्तता कारणात् ते अनुपस्थिताः आसन्। अद्य ते महोदयाः उपस्थिताः सन्ति इति हेतोः तान् महोदयान् अनुरुन्धे अस्माकम् अद्य कार्यक्रमविषये किञ्चित् कथयन्तु। सुकान्त कुमार सेनापति महोदय। नमः सर्वेभ्यः विद्वद्भ्यः। महानयं प्रमोदस्य अवसरः यद्वयं व्यासश्री परिवार सदस्याः सर्वे सम्मिलिताः इति। तत्रापि विशिष्य आचार्य हरिकृष्ण शतपथि महोदयानां मार्गदर्शने अस्माकं व्याख्यानपरम्परा चलति इति इदानीं प्रायः आभारतं विदितचरमेव वर्तते एषः विषयः। अद्य प्रथमतः वैदिकवाङ्मयस्य आसीत्, ततः परं दर्शनवाङ्मयस्य, इदानीं व्याकरणवाङ्मयस्य अपि शृङ्खला अद्य सम्पूर्तिं गता इति महान् सन्तोषः वर्तते। इतः परं चिन्तयामि अलङ्कारशास्त्रस्य साहित्यशास्त्रस्य भविष्यति इति, अथवा यथा बुद्धेश्वर महोदय सूचयिष्यति। परन्तु मम दौर्भाग्यं, मम भाग्य अपचयात् अहं व्याकरणव्याख्यानेषु बहुत्र सम्मिलितः न अभवम्। कारणम् अत्र विश्वविद्यालयस्य विविधकार्याणि तथा प्रचलन्ति। विशिष्य इदानीम् एमर्जेन्सी मध्ये न्याक् निमित्तं कार्यं प्रचलति। यः कार्यं करोति तस्य उपरि तु कार्यभारः भवत्येव। तेन अहं श्रान्तः भवामि स्म। कदाचित् भानुवासरेपि गन्तव्यं भवति, पुनः मीटिङ्ग् भवति चेत् सर्वत्र स्थातव्यं भवति। तेन कारणेन अहं प्रायः उपमासतः एकमासतः प्रायः अहं न श्रुतवान्, अथवा सार्ध एकमासं स्यात्। इदानीम् अद्यापि डॉक्टर बुद्धेश्वर षडङ्गी महोदयस्य आकस्मिकरूपेण मया सूचना दृष्टा। पुनः आचार्य गोपबन्धुमिश्र महोदयं बहुदिनेभ्यः पूर्वं श्रुतवान्, अवश्यं श्रोष्यामि इति अहं तत्र कार्यं कुर्वन् प्रविष्टः, गृहे उपविश्य कार्यं कुर्वन् प्रविष्टः। अतः अहं सर्वेषां संस्कृतविदुषां हार्दिकं कृतज्ञतां विनिवेदयामि। अस्माकं व्यासश्री ज्ञानधारायाः मध्ये ये अथवा ज्ञानयज्ञे ये आहुतिं दत्तवन्तः तेभ्यः मदीयां नतनतिं समर्पयामि। अपि च अस्माकं ये युवविद्वांसः एतस्मिन् कर्मणि सततं निरताः भवन्ति तेषाम् उत्तरोत्तर अभिवृद्धिं कामयमानः विरमामि। जयतु भारतं, जयतु संस्कृतम्। धन्यवादाः सर्वेभ्यः। धन्यवादाः आचार्याः। इदानीम् अस्माभिः सह संयुक्ताः सन्ति अस्माकं सञ्चालक महोदयाः आचार्याः प्रियव्रत मिश्र महोदयाः। कार्यव्यस्तता कारणात् प्रथमतः ते अनुपस्थिताः आसन्। इमे जुबानः कवयः अस्माकं कार्यक्रमस्य सञ्चालकाः सन्ति। इदानीम् अनुरुन्धे धन्यवाद अर्पणार्थम् अहं प्रियव्रत महोदयम् अनुरुन्धे। एकेन वाक्येन सदस्यस्पते नमो नमः। आदौ क्षन्तव्योऽयं जनः। इदानीं मार्गे गच्छन्नेव अत्र अस्मि, अतः कदाचित् रवः श्रूयेत, तदर्थं क्षन्तव्योऽयं किङ्करः। तथापि मम दौर्भाग्यात् अद्य अन्तिम आहुति व्याकरण श्रृङ्खलाया या अन्तिम आहुति आसीत् मुखात् तत् श्रोतुं न शक्तवान्। तथापि यदा कार्यं समाप्तं झटित्येव प्रविष्टवान् अत्र। अतः मार्गे एव अस्मि।
नितान्तम् अस्माकं समेषामपि हर्षावहमिदं यद् अस्माकं प्रार्थनाम् उररीकृत्य आचार्य गोपबन्धु मिश्र महाभागाः अत्र समागत्य समापन सम्पूर्ति व्याकरणशृङ्खलायाः सम्पूर्ति समारोहे प्रस्तुतवन्तः। नितान्तं व्यस्ताः सन्तोपि यदा अस्माभिः इदं प्राथम्येन प्रार्थना विहिता तदानीं झटित्येव अस्तु अहम् अवश्यम् उपस्थास्ये इति उक्त्वा अस्मान् सनाथीकृतवन्तः। अतः तादृशानां सरलहृदयानाम् आचार्याणां भक्तिकुसुमाञ्जलिं विनिवेद्य कार्तज्ञवचांसि अत्र विनिवेदयामि। तथैव अस्य सम्पूर्णस्य कार्यजातस्य आधारभूताः अस्माकं प्रेरकाः अस्माकं मार्गदर्शकाः आचार्याः हरे कृष्ण शतपथिवर्याः, तथैव प्रतिरविवासरम् उपस्थाय समीक्षणं कुर्वन्ति आचार्याः किशोरचन्द्र पाढीवर्याः, समुपदेष्टारः आचार्याः प्रोफेसर् सुकान्तकुमार सेनापतिवर्याः, ते समेपि अस्माकं पृष्ठतः स्थित्वा अस्मान् सर्वदा सारस्वतकर्मणि अस्मान् प्रचोदयन्ति। तेभ्योऽपि आचार्येभ्यो नतशिरसा अत्र सविनयं प्रणामाञ्जलिं विनिवेद्य कार्तज्ञवचांसि विनिवेदयामि। अन्ये अत्र आधारत्वेन अस्य कार्यक्रमस्य आधारभूताः आचार्याः बुद्धेश्वर षडङ्गिवर्याः, स्वागतिकाः आचार्याः प्रशान्तकुमार महलावर्याः, अन्ये च वरिष्ठाः आचार्याः अत्र ये खलु उपस्थिताः सन्ति तेषां समेषां चरणारविन्दयोः प्रणतिततीः विनिवेद्य उपस्थितानां शुश्रूषूणां छात्राणां कृते कार्तज्ञवचांसि विनिवेद्य विस्तरात् विरम्रमे क्षन्तव्य पुनः पुनः यतो हि मार्गे अस्मि इदानीं यानानि आयान्ति इति कृत्वा। अस्तु इदानीं धन्यवादः। इदानीम् आचार्य बुद्धेश्वर षडङ्गी महोदयः अनुरुध्यन्ते। आगामिनि भानुवासरे कः कार्यक्रमः भविष्यति अस्मिन् विषये सूचनां दत्त्वा तत्र कार्यक्रमस्य समाप्तिं। अस्तु, धन्यवाद प्रियव्रतः। वस्तुतः सामान्यजनाः अपि जानीयुः यत् संस्कृतस्य कार्यक्रमः सर्वत्र चलति। इयं भाषा इदानीमपि जनभाषात्वेन एतदर्थम् अस्माभिः प्रार्थना कृता, प्रार्थना अपि सफली जाता। अस्तु, तदर्थं पुनः पुनः धन्यवादः। कार्यक्रमस्य यदा स्क्रीनिंग क्रियते तदा तु अस्माकं ये महन्तः विद्वांसः अस्माभिः सह संयुक्ताः सदा सर्वदा प्रकृष्ट उपदेष्टारः आचार्य सुकान्तकुमार सेनापति महोदयाः, ते तु सर्वदा निर्दिशन्ति यत् किमपि भवतु नाम जे यस्मिन् शास्त्रे विशेषतः यस्मिन् विषये तलस्पर्शिनः तानेव आहूय कार्यक्रमं परिचालयन्ति। यतोहि एतादृशः कार्यक्रमः अन्यत्र कुत्रापि न भवति, एतादृशः सङ्कल्पोऽपि न केनापि स्वीकृतः। अतः प्रसङ्गेऽस्मिन् तेषां चरणकमले अपि धन्यवादपुष्पमहं व्याहरामि। नाधिकं वक्तव्यं। गोपबन्धु मिश्र महोदय सदा सर्वदा अस्माकं हितेच्छवः। प्रायशः तेषां पञ्चमं वा षष्ठं व्याख्यानमिदं व्यासश्री परिवारे, किन्तु व्याकरणशृङ्खलायां ते तु अद्य पुर्णाहुतिं प्रदत्तवन्तः। वयं धन्यधन्याः। शशिकान्त झा महोदयानां पौरोहित्येन प्रारब्धोऽयं यज्ञः व्याकरणयज्ञः अद्य तु समाप्तिं गच्छति। आचार्याणां गोपबन्धु मिश्र महोदयानां गोपबन्धु नाम श्रवणेन एव विशेषतः भारतीय उत्कलीयानां हृदये कश्चन स्पन्दः जायते। केयं सेवा इति कथनेन गोपबन्धु महोदयात् एव सेवायाः परिभाषां भवन्तः जानन्ति। एतदर्थं या संस्कृतस्य सेवा अस्माभिः कृता तेषां गोपबन्धु महोदयानामेव आशीर्वादेन इति कथनेन काचित् विप्रतिपत्तिर्न भवति। अस्तु, समयः सञ्जातः भवतु नाम करुणातापकाले करुणाताप विनाशनार्थं बहुषधिरूपेण शास्त्रज्ञानम् अत्र प्रदीयते। एतदर्थम् अयं कार्यक्रमः आगामिनि भानुवासरे वयं श्रोष्यामः भारतस्य लब्धप्रतिष्ठाः विद्वांसः येषां कंठे सरस्वती सदा सर्वदा नृत्यते, लक्ष्मी शिरसि वर्तते, तेषाम् आचार्याणां मुखारविन्दात् वयं श्रोष्यामः काव्यतत्त्व समीक्षा इति विषयम् उररीकृत्य। काव्यशास्त्रम् उररीकृत्य 20 व्याख्यानानि भविष्यति। तदनन्तरं रिसर्च मेथोडोलॉजी एंड कंप्यूटर साइंस, अर्थात नेट परीक्षायां
यह पाठ्यक्रमः वर्तते तत्र पाठ्यक्रमे ये विषयाः सन्ति सर्वेषां विषयाणामेव चर्चा अत्र भविष्यति। एतदर्थम् अस्माभिः सङ्कल्पं गृहीतः अस्माभिः सङ्कल्पः गृहीतः यत् काव्यशास्त्रस्य बहवः विषयाः सन्ति तथापि 20 व्याख्याने एव समापयामः। तत्र अस्माकं काव्यशास्त्रस्य जज्ञे प्रथमं तावत् पुरोहितं भवतु वा जजमानः प्रथमः जजमानस्तु अस्माकमेव प्रियाः गुरवः भवन्ति आचार्य हरे कृष्ण सत्पथि महोदयाः। तेषां मुखारविन्दात् वयं काव्यतत्त्वसमीक्षा इति विषयम् उदरीकृत्य एव काव्ययात्रायाः प्रारम्भं करिष्यामः। स्वागतिकरूपेण उपस्थिताः सन्ति तदा अन्येपि आशु कवयः लब्धप्रतिष्ठाः विद्वांसः आलङ्कारिकः प्रमोदचन्द्र मिश्र महोदयाः संयोजकत्वेन उपस्थिताः भविष्यन्ति आचार्याः सोमनाथ दास महोदयाः। अनेनैव प्रकारेण कार्यक्रमः पुनः चलिष्यति और आचार्याणां सत्पथि महोदयानां निर्देशानुसारेण शास्त्रं प्रत्येकं शास्त्रम् उदरीकृत्य एव वॉल्यूम् भविष्यति अर्थात् 4-5 वा वॉल्यूम् भविष्यति। तत्र सर्वेषां व्याख्यानानां यथा विलम्बो भवतु नाम किन्तु प्रकाशनम् अवश्यं भविष्यति। अस्तु अद्य समय सञ्जातः। इदानीं शान्तिपाठार्थम् अहम् अनुरुन्धे उमाकान्त पण्डा महोदयः। सर पण्डा सर। हरि ओम देहो शांति अंतरिक्षम शांति पृथ्वी शांति रापः शांति ओषधय शांति वनस्पतय शांति विश्वे देवा शांति ब्रह्म शांति सर्वं शांति शांतिरेव शांति सामा शांतिरेधि। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम स्वस्ति प्रजाभ्यो परिपालयन्तं न्यायेन मार्गे न महिषा गोब्राह्मणेभ्यो शुभमस्तु नित्यं लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। ओम बहुत धन्यवादाः उमाकान्त पण्डा महोदय अस्माकं महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केन्द्रस्य इमे भवन्ति निर्देशकाः। केरलतः प्रारभ्य काश्मीरं यावत् बहवः विद्वांसः अत्र महेश जी उपस्थिताः सन्ति। अन्येपि कुलदीप कुमार महोदयः नारायण महोदयः सर्वे उपस्थिताः। सर्वेषां कृते धन्यवादाः। इदानीम् अन्म्यूट् कुर्वन्तु। विश्वकल्याणार्थं वयं तावत् सामूहिक प्रार्थनां करिष्यामः। ओम सर्वे भवन्तु सुखिनः सर्वे रामयामि सर्वे पश्यन्तु मा कश्चित् दुःखभाग् ओम शान्ति शान्ति जयतु भारतम जयतु संस्कृतम बोल संस्कृत माता की जय।